श्रीमद्वाल्मीकि रामायणं युद्धकाण्डम् एकषष्टितमः सर्गः। ततो रामः महातेजा धनुरादाय वीर्यवान् किरीटिनं महाकायं कुम्भकर्णं ददर्शः। तं दृष्ट्वा राक्षसश्रेष्ठं पर्वत आकारदर्शनं क्रममाणम् इव आकाशं पुरा नारायणं यथा स तोय अम्बुदसङ्काशं काञ्चन अङ्गदभूषणं दृष्ट्वा पुनः प्रदुद्राव वानराणां महाचमूः विद्रुतां वागिनीं दृष्ट्वा वर्धमानं च राक्षसं स विस्मितम् इदं रामः विभीषणम् उवाचः। को असौ पर्वतसङ्काशः किरीटी हरिलोचनः लङ्कायां दृश्यते वीरः स विद्युत् इव तोयदः पृथिव्यां केतुभूतो असौ महान् एको अत्र दृश्यते। यं दृष्ट्वा वानराः सर्वे विद्रवन्ति ततस्ततः आचक्ष्व सुमहान् को असौ रक्षः वा यदि वा असुरः न मया एवं विधं भूतं दृष्टपूर्वं कदाचन। सम्पृष्टः राजपुत्रेण रामेण अक्लिष्टकर्मणा विभीषणः महाप्राज्ञः काकुत्स्थम् इदमब्रवीत् येन वैवस्वतः युद्धे वासवश्च पराजितः स एष विश्रवसः पुत्रः कुम्भकर्णः प्रतापवान् अस्य प्रमाणसदृशः राक्षसः अन्यः न विद्यते। एतेन देवायुधिदानवाश्च यच्छाभुजङ्गाः पिशिताशनाश्च गन्धर्वविद्याधरकिन्नराश्च सहस्रशः राघव सम्प्रभग्नाः शूलपाणिं विरूपाक्षं कुम्भकर्णमहाबलं हन्तुं न शेकुः त्रिदशाः कालो अयमिति मोहिताः। प्रकृत्या हि एष तेजस्वी कुम्भकर्णः महाबलः अन्येषां राक्षसेन्द्राणां वरदान कृतं बलं बालेन जातमात्रेण क्षुधार्तेन महात्मना भक्षितानि सहस्राणि प्रजानां बहूनि अपि तेषु सम्भक्ष्यमाणेषु प्रजा भयनिपीडिताः यान्ति स्म शरणं शक्रं तमसि अर्थं निवेदयन् स कुम्भकर्णं कुपितः महेन्द्रः जगान वज्रेण शितेन वज्रे स शक्रव्रज अभिहतः महात्मा चचालकोपा च वृषं ननाद। तस्य नानद्यमानस्य कुम्भकर्णस्य रक्षसः श्रुत्वा निनादं वित्रस्ताः प्रजा भूयः वितत्रसुः। ततः क्रुद्धः महेन्द्रस्य कुम्भकर्णः महाबलः निष्कृष्य ऐरावदात् दन्तं जगान उरसि वासवं कुम्भकर्णप्रहार आर्तः विजज्वाल स वासवः। ततो विषेदुः सहसा देवा ब्रह्मर्षिदानवाः प्रजाभिः सह शक्रश्च ययौ स्थानं स्वयंभुवः। कुम्भकर्णस्य दौरात्म्यं शशंसुहूते प्रजापतेः प्रजानां भक्षणं चापि देवानां चापि दर्शनम् आश्रमध्वंसनं चापि परस्त्रीहरणं भृशम् एवं प्रजायति तु एष भक्षयिष्यति नित्यशः अचिरेण एव कालेन शून्यः लोको भविष्यति। वासवस्य वच श्रुत्वा सर्वलोकपितामहः रक्षांसि आवाहयामास कुम्भकर्णं ददर्शः। कुम्भकर्णं समीक्ष्य एव वितत्रास प्रजापतिः कुम्भकर्णम् अथ आश्वस्तः स्वयंभूः इदमब्रवीत् ध्रुवं लोकविनाशाय पौलस्त्येन असि निर्मितः तस्मात् त्वम् अद्य प्रभृति मृतकल्पः शयिष्यसे। ब्रह्मशाप अभिभूतो अथ निपपात अग्रतप्रभोः। ततः परमसम्भ्रान्तः रावणः वाक्यमब्रवीत् प्रवृद्धः काञ्चनो वृक्षः फलकाले निकृत्यते न नप्तारं स्वकं न्यायं शप्तुम् एवं प्रजापते न मिथ्यावचनश्च त्वं स्वप्स्यति ये इव न संशयः। कालस्तु क्रियतामस्य शयने जागरे तथा रावणस्य वचः श्रुत्वा स्वयंभूः इदमब्रवीत् शयिता हि एष षण्मासं एक अहं जागरिष्यति। एकेन अङ्घातु असौ वीरः चरन् भूमिं बुभुक्षितः व्यात्त आस्यः भक्षयेत् लोकान् संवृद्ध इव पावकः। सो असौ व्यसनमापन्नः कुम्भकर्णम् अबोधयत् त्वत्पराक्रमभीतश्च राजा सम्प्रति रावणः स एष निर्गतो वीरः शिबिरात् भीमविक्रमः वानरान् वृषसंक्रुद्धः भक्षयन् परिधावति। कुम्भकर्णं समीक्ष्य एव हरयः अद्य प्रदुद्रुवुः कथं येनं रणे क्रुद्धं वारयिष्यन्ति वानराः उच्यन्तां वानराः सर्वे यन्त्रम् एतत्सम् उच्छ्रितम् इति विज्ञाय हरयः भविष्यन्ति इह निर्भयाः। विभीषणवच श्रुत्वा हेतुमत् सुमुख उद्गतम् उवाच राघवः वाक्यं नीलं सेनापतिं तदा गच्छ सैन्यानि सर्वाणि व्यूह्य तिष्ठस्व पावके द्वाराणि आधाय लङ्कायाः चर्याश्च
अस्य अथ संक्रमान् शैलशृङ्गानि वृक्षांश शिलाश्चापि उपसंहरन् भवन्तः स आयुधाः सर्वे वानराः शैलपाणयः राघवेण समादिष्टः नीलः हरिचमूपतिः शशास वानर अनीकं यथावत् कपिकुञ्जरः ततो गवाक्षः शरभः हनुमान् अङ्गदः तथा शैलशृङ्गानि शैलाभाः गृहीत्वा द्वारम् अभ्ययुः रामवाक्यम् उपश्रुत्य हरयः जितकाशिनः पादपैः अर्दयन् वीराः वानराः परवाहिनी ततो हरीणां तदनीकमुग्रं रराज शैल उद्यत वृक्षहस्तं गिरेः समीप अनुगतं यथैव महा अम्बोदरजालमुग्रम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 61तमः सर्गः सीतारामाभ्यां नमः 62तमः सर्गः स तु राक्षसशार्दूलः निद्रां मध समाकुलः राजमार्गं श्रियाजुष्टं ययौ विपुलविक्रमः राक्षसानां सहस्रैश्च वृतः परमदुर्जयः गृहेभ्यः पुष्पवर्षेण कीर्यमाणः तदा ययौ स हेमजालविततं भानुभास्वरदर्शनं ददर्श विपुलं रम्यं राक्षसेन्द्रनिवेशनं स तत्तदा सूर्य इव अभ्रजालं प्रविश्य रक्षोधिपतेः निवेशनं ददर्श दूरे अग्रजम् आसनस्थं स्वयंभुवं शक्र इव आसनस्थं भ्रातुः स भवनं गच्छन् रक्षो गणसमन्वितः कुम्भकर्णः पदन्यासैः अकम्पयत मेदिनीं सो अभिगम्य गृहं भ्रातुः कक्ष्याम् अभिविगाह्य च ददर्श उद्विग्नम् आसीनं विमाने पुष्पके गुरुम् अथ दृष्ट्वा दशग्रीवः कुम्भकर्णम् उपस्थितं तूर्णमुत्थाय संहृष्टः सन्निकर्षम् उपानयत् अथ आसीनस्य पर्यङ्के कुम्भकर्णः महाबलः भ्रातुः भवन्दे चरणौ किं कृत्यम् इति च अब्रवीत् उत्पत्य च एनं मुदितः रावणः परिशस्वजे स भ्रात्रा सम्परिष्वक्तः यथावच्च अभिनन्दितः कुम्भकर्णः शुभं दिव्यं प्रतिपेदे वर आसनं स तदा आसीनम् आश्रित्य कुम्भकर्णः महाबलः संरक्तनयनः क्रोधात् रावणं वाक्यमब्रवीत् किमर्थम् अहम् आदृत्य त्वया राजन् प्रबोधितः शंस कस्मात् भयं ते अत्र को वा प्रेतः भविष्यति भ्रातरं रावणः कृतं कुम्भकर्णम् अवस्थितं रोषेण परिवृत्ताभ्यां नेत्राभ्यां वाक्यमब्रवीत् अद्य ते सुमहान् कालः शयानस्य महाबल सुषुप्तः त्वं न जानीषे मम रामकृतं भयं येष दाशरथिः श्रीमान् सुग्रीवसहितः बलि समुद्रं लङ्घयित्वा तु मूलं नः परिकृन्तति हन्त पश्यस्व लङ्कायां वनानि उपवनानि च सेतुना सुखम् आगत्य वानर एकार्णवं कृतं ये राक्षसाः मुख्यतमाः हताः ते वानरैः युधि वानराणां क्षयं युद्धे न पश्यामि कथञ्चन न चापि वानरा युद्धे जितपूर्वाः कदाचन तदेतद्भयमुत्पन्नं त्रायस्व इह महाबल नाशय त्वम् इमान् अद्य तदर्थं बोधितः भवान् सर्वक्षपितकोशं च स त्वम् अभ्युपपद्य मां त्रायस्व इमां पुरीं लङ्कां बालवृद्ध अवशेषितां भ्रातुरर्थे महाबाहो कुरु कर्म सुदुष्करं मया एवं न उक्तपूर्वः हि भ्राता कश्चित् परन्तप त्वयि अस्ति मम च स्नेहः परा संभावना च मे देवासुरेषु युद्धेषु बहुशः राक्षसऋषभ त्वया देवाः प्रतिव्यूह्य निर्जिताः च असुराः युधि तदेतत् सर्वमातिष्ठ वीर्यं भीमपराक्रमं न हि ते सर्वभूतेषु दृश्यते सदृशो बलि कुरुष्व मे प्रियहितं एतदत् उत्तमं यथा प्रियं प्रियरणबान्धवप्रिय स्वतेजसा व्यथया सपत्नवाहिनीं शरद्घनं पवन इव उद्यतो महान् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 62तमः सर्गः सीतारामाभ्यां नमः 63तमः सर्गः तस्य राक्षसराजस्य निशम्य परिदेवितं कुम्भकर्णः बभाष इदं वचनं प्रजहास च दृष्टः दोषो हि यो अस्माभिः पुरा मन्त्रविनिर्णये हितेषु अनभियुक्तेन सो अयम् आसादितः त्वया शीघ्रं खलु अभ्युपेतं त्वां फलं प्रापस्य कर्मणः निरयेषु एव पतनं यथा दुष्कृतकर्मणः प्रथमं वै महाराज कृत्यमेतत् अचिन्तितं केवलं वीर्यदर्पेण न अनुबन्धः विचारितः यः पश्चात् पूर्वकार्याणि कुर्यात् ऐश्वर्यमास्थितः पूर्वं च उत्तरकार्याणि न स वेद
निषेध नय अनयौ देशकालविहीनानि कर्माणि विपरीतवत् क्रियमाणानि दुष्यन्ति हवींषि अप्रयतेषु इव त्रयाणां पञ्चदा योगं कर्मणां यः प्रपद्यते सचिवैः समयं कृत्वा स सम्यक् वर्तते पथि यथा आगमं च यो राजा समयं च चिकीर्षति बुध्यते सचिवैः बुद्ध्या सुहृदश्च अनुपश्यति धर्ममर्थं हि कामं वा सर्वान् वा रक्षसां पथे भजेत पुरुषः काले त्रीणि द्वन्द्वानि वा पुनः त्रिषु च एतेषु यत् श्रेष्ठं श्रुत्वा तत् न अवबुध्यते राजा वा राजमात्रो वा व्यर्थं तस्य बहुश्रुतम् उपप्रदानं सान्त्वं च भेदं काले च विक्रमं योगं च रक्षसां श्रेष्ठ तौ उभौ च नय अनयौ काले धर्मार्थकामान् यः सन्मन्त्रय सचिवैः सह निषेवेथ आत्मवान् लोके न स व्यसनम् आप्नुयात् हित अनुबन्धम् आलोक्य कुर्यात् कार्यम् इह आत्मनः राजा सह अर्थतत्त्वज्ञैः सचिवैः बुद्धिजीविभिः अनभिज्ञाय शास्त्रार्थान् पुरुषाः पशुबुद्धयः प्रागल्भ्यात् वक्तुमिच्छन्ति मन्त्रिषु कृताः आशास्त्रविदुषां तेषां कार्यं न अभिहितं वचः अर्थशास्त्र अनभिज्ञानां विपुलां श्रियम् इच्छताम् अहितं च हिताकारं दार्ष्ट्यात् जल्पन्ति ये नराः अवश्यं मन्त्रबाह्याः ते कर्तव्याः कृत्यदूषकाः विनाशयन्तः भर्तारं सहिताः शत्रुभिः बुधैः विपरीतानि कृत्यानि कारयन्ति इह मन्त्रिणः तान् भर्ता मित्रसङ्काशान् अमित्रान् मन्त्रनिर्णये व्यवहारेण जानीयात् सचिवान् उपसंहितान् चपलस्य इह कृत्यानि सहसा प्रदावतः छिद्रम् अन्ये प्रपद्यन्ते क्रौञ्चस्य कम् इव द्विजाः यो हि शत्रुम् अवज्ञाय आत्मानं न अभिरक्षति अवाप्नोति हि सः अनर्थान् स्थानाच्च अवरोप्यते यदुक्तम् इह ते पूर्वं प्रियया मे अनुजेन वच तदेव नः हितं वाक्यं यथा इच्छसि तथा कुरु तत्तु श्रुत्वा दशग्रीवः कुम्भकर्णस्य भाषितं भृकुटिं चैव संचक्रे क्रुद्धश्च येनम् अभाषत मान्यः गुरुः इव आचार्यः किं मां त्वम् अनुशाससे किमेवं वाक्शमं कृत्वा यद्युक्तं तद्विधीयतां विभ्रमात् चित्तमोहात् वा बलवीर्य आश्रयेण वा न अभिपन्नम् इदानीं यत् व्यर्था तस्य पुनः कथा अस्मिन् काले तु यद्युक्तं तद् इदानीं विचिन्त्यतां गतं तु न अनुशोचन्ति गतं तु गतमेव हि मम अपनयजं दोषं विक्रमेण समीकुरु यदि खलु अस्ति मे स्नेहः विक्रमं वा अधिगच्छसि यदि कार्यं मम एतत्ते हृदि कार्यतमं मतं स सुहृत् यः विपन्नार्थं दीनम् अभ्युपपद्यते सः बन्धुः यः अपनीतेषु साहाय्याय उपकल्पते तम् अत एवं ब्रुवाणं सह वचनं धीरदारुणं रुष्टः अयमिति विज्ञाय शनैः श्लक्ष्णम् उवाचः अतीव हि समालक्ष्य भ्रातरं क्षुभित इन्द्रियं कुम्भकर्णः शनैः वाक्यं बभाषे परिसान्त्वयन् शृणु राजन् अवहितः मम वाक्यम् अरिन्दम अलं राक्षसराजेन्द्र सन्तापम् उपपद्यते रोषं च सम्परित्यज्य स्वस्थः भवितुमर्हसि न एतत् मनसि कर्तव्यं मयि जीवति पार्थिव तम् अहं नाशयिष्यामि यत्कृते परितप्यते अवश्यं तु हितं वाच्यं सर्व अवस्थं मया तव बन्धुभावात् अभिहितं भ्रातृस्नेहाच्च पार्थिव सदृशं यच्च काले अस्मिन् कर्तुं स्नेहेन बन्धुना शत्रूणां कथनं पश्य क्रियमाणं मया रणे अद्य पश्य महाबाहो मया समरमूर्धिनि हते रामे सह भ्रात्रा द्रवन्तीं हरिवाहिनीम् अद्य रामस्य तद्दृष्ट्वा मया आनीतं रणात् शिरः सुखी भव महाबाहो सीता भवतु दुःखिता अद्य रामस्य पश्यन्तु निधनं सुमहत्प्रियं लङ्कायां राक्षसाः सर्वे एते निहतबान्धवाः अद्य शोकपरीतानां स्वबन्धुवध शोचिनां
शत्रोः युधि विनाशेन करोमि अश्रुप्रमार्जनम् अद्य पर्वतसङ्काशं स सूर्यम् इव तोयदं विकीर्णं पश्य समरे सुग्रीवं प्लवगेश्वरं कथं च राक्षसैः येभिः मया च परिसान्त्वितः जिगांसुभिः दाशरथिं व्यतसे त्वं सदा अनग मां निहत्य किल त्वां हि निहनिष्यन्ति राघवः न अहम् आत्मनि सन्तापं गच्छेयं राक्षसाधिप कामं तु इदानीम् अपि मां व्यादिश त्वं परन्तप न परः प्रेक्षणीयः ते युद्धाय अतुलविक्रम अहम् उत्सादयिष्यामि शत्रून् तव महाबलान् यदि शक्रः यदि यमः यदि पावकमारुतौ तानहं योधयिष्यामि कुबेरवरुणौ अपि गिरिमात्रशरीरस्य शितशूलधरस्य च मे नर्दतः तीक्ष्णदंष्ट्रस्य बिभीयाथ वै पुरन्दरः अथवा त्यक्तशस्त्रस्य मृद्नतः तरसा रिपून् न मे प्रतिमुखः कश्चित् स्थातुं शक्तः जिजीविषुः नैव शक्त्या न गदया न असिना निशितैः शरैः हस्ताभ्यामेव संरभ्य हनिष्यामि स वज्रिणं यदि मे मुष्टिवेगं स राघवः अद्य सहिष्यति ततः पास्यन्ति बाणओगाः रुधिरं राघवस्य मे चिन्तया तप्यसे राजन् किमर्थं मयि तिष्ठति सो अहं शत्रुविनाशाय तव निर्यातुम् उद्यतः मुञ्च रामात् भयं घोरं निगनिष्यामि संयुगे राघवं लक्ष्मणं चैव सुग्रीवं च महाबलं हनुमन्तं च रक्षोग्रं येन लङ्का प्रदीपिता हरिं च भक्षयिष्यामि संयुगे समुपस्थिते असाधारणमिच्छामि तव दातुं महद्यशः यदि च इन्द्रात् भयं राजन् यदि चापि स्वयंभुवः ततो अहं नाशयिष्यामि न ईशं तम इव अंशुमान् नैशं तमैव अंशुमान् अपि देवाः शैष्यन्ते मयि क्रुद्धे महीतले यमं च शमयिष्यामि भक्षयिष्यामि पावकम् आदित्यं पातयिष्यामि स नक्षत्रं महीतले शतक्रतुं वदिष्यामि पास्यामि वरुणालयं पर्वतां चूर्णयिष्यामि धारयिष्यामि मेदिनीं दीर्घकालं प्रसुप्तस्य कुम्भकर्णस्य विक्रमम् अद्य पश्यन्तु भूतानि भक्ष्यमाणानि सर्वशः न तु इदं त्रिदिवं सर्वम् आहारः मम पूर्यते वदेन ते दाशरथेः सुखावहं सुखं समाहर्तुम् अहं व्रजामि निकत्य रामं सह लक्ष्मणेन खादामि सर्वान् हरियूतमुख्यान् रमस्वराजन् पिब च अद्य वारुणीं कुरुष्व कृत्यानि विनीय दुःखं मया अद्य रामे गवितेयमक्षयं चिराय सीता वशगा भविष्यति इति रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 63तमः सर्गः सीतारामाभ्यां नमः 64तमः सर्गः तद् उक्तम् अतिकायस्य बलिनः बाहुशालिनः कुम्भकर्णस्य वचनं श्रुत्वा उवाच महोदरः कुम्भकर्णकुले जातः दृष्टः प्राकृतदर्शनः अवलिप्तो न शक्नोषि कृत्यं सर्वत्र वेदितुं न हि राजा न जानीते कुम्भकर्ण नय अनयौ त्वं तु कैशोरकात् दृष्टः केवलं वक्तुमिच्छसि स्थानं वृद्धिं च हानिं च देशकालविधानवित् आत्मनश्च परेषां च बुध्यते राक्षसर्षभः यत् तु अशक्यं बलवता वक्तुं प्राकृतबुद्धिना अनुपासितवृद्धेन कः कुर्यात् तादृशं बुधः यांस्तु धर्मार्थकामांस्त्वं ब्रवीषि पृथग् आश्रयान् अवबोद्धुं स्वभावेन न हि लक्षणम् अस्ति तान् कर्म चैव हि सर्वेषां कारणानां प्रयोजनं श्रेयः पापीयसां च अत्र फलं भवति कर्मणां निःश्रेयस फलौ एव धर्मार्थौ इतरौ अपि अधर्म अनर्थयोः प्राप्तं फलं च प्रत्यवायिकं येह लौकिकपारख्यं कर्मं पुंभिः निषेव्यते कर्मणि अपि तु कल्याणि लभते काममास्थितः तत्र क्षिप्तम् इदं राज्ञा हृदि कार्यं मतं च नः शत्रौ हि साहसं यत् तत् किम् इव अत्र अपनीयते एकस्य एव अभियाने तु हेतुः यः प्राहृतः त्वया तत्रापि अनुपपन्नं ते वक्ष्यामि यद् असाधु च येन पूर्वं जनस्थाने बहवः अतिबलाः हताः राक्षसा राघवं तं
त्वं कथम् एकः जयिष्यसि ये पूर्वं निर्जिताः तेन जनस्थाने महौजसः राक्षसान्तान् पुरे सर्वान् भीतान् अद्य न पश्यसि तं सिंहम् इव संक्रुद्धं रामं दशरथात्मजं सर्पं सुप्तम् अहो बुद्ध्वा प्रबोधयितुम् इच्छसि ज्वलन्तं तेजसा नित्यं क्रोधेन च दुरासदं कः तं मृत्युमिव असह्यम् आसादयितुम् अर्हति संशयस्थम् इदं सर्वं शत्रोः समासने एकस्य गमनं तात न हि मे रोचते भृशं हीन अर्थस्तु समृद्धार्थं कः रिपुं प्राकृतं यथा निश्चितं जीवितत्यागे वशम् आनेतुमिच्छति यस्य नास्ति मनुष्येषु सदृशः राक्षसोत्तम कथम् आशंससे योद्धुं तुल्येन विवस्वतोः एवमुक्त्वा तु संरब्धं कुम्भकर्णं महोदरः उवाच रक्षसां मध्ये रावणं लोकरावणं लब्ध्वा पुरस्ताद् वैदेही किमर्थं त्वं विलम्बसे यदि इच्छसि तदा सीता वशगाते भविष्यति दृष्टः कश्चित् उपायः मे सीता उपस्थानकारकः रुचितश्चेत् स्वया बुद्ध्या राक्षसेन्द्र ततः शृणु अहं द्विजिह्वः संह्रादि कुम्भकर्णः वितर्दनः पञ्च रामवधाय एते निर्यान्ति इति अवघोषय ततो गत्वा वयं युद्धं दास्यामः तस्य यत्नतः जेष्यामः यदि ते शत्रून् न उपायैः कार्यमस्तिनः अतः जीवति नः शत्रुः वयं च कृतसंयुगाः ततः सम् अभिपत्स्यामः मनसा यत् समीक्षितं वयं युद्धात् इह येष्यामः रुधिरेण समुचिताः विदार्य स्वतनुं बाणैः रामनामाङ्कितैः शरैः भक्षितः राघवः अस्माभिः लक्ष्मणश्च इति वादिनः ततः पादौ गृहीष्यामः त्वं नः कामं प्रपूरय ततो अवघोषय पुरे गजस्कन्देन पार्थिव हतो रामः सह भ्रात्रा स सैन्य इति सर्वतः प्रीतः नाम ततो भूत्वा भृत्यानां त्वम् अरिन्दम भोगांश्च परिवारांश्च कामान् वसु च दापय ततो माल्यानि वासांसि वीराणाम् अनुलेपनं पेयं च बहु योधेभ्यः स्वयं च मुदितः पिब ततो अस्मिन् बहुलीभूते कौलीने सर्वतो गते भक्षितः सुसहृद् रामः राक्षसैः इति विश्रुते प्रविश्य आश्वास्य चापि त्वं सीतां रहसि सान्त्वयन् धनधान्यैश्च कामैश्च रत्नैश्च एनां प्रलोभय अनया उपदया राजन् भूयः शोक अनुबन्धया अकामा त्वद्वशं सीता नष्टनाथा गमिष्यति रमणीयं हि भर्तारं विनष्टम् अधिगम्य सा नैराश्यात् स्त्रीलघुत्वाच्च त्वद्वशं प्रतिपत्स्यते सा पुरा सुखसमृद्धा सुखार्हा दुःखकर्षिता त्वयि अधीनं सुखं ज्ञात्वा सर्वथा एव गमिष्यति एतत् सुनीतं मम दर्शनेन रामं हि दृष्ट्वा एव भवेत् अनर्थः इहैव ते सेत्स्यति मा उत्सुको भूः महान् अयुद्धेन सुखस्य लाभः अनष्टसैन्यः हि अनवाप्तसंशयः रिपुं तु अयुद्धेन जयन् जनाधिपः यशश्च पुण्यं च महान् महीपते श्रियं च कीर्तिं च चिरं समश्नुते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 64तमः सर्गः सीतारामाभ्यां नमः। पंचषष्टितमः सर्गः स तथा उक्तस्तु निर्भत्स्य कुम्भकर्णः महोदरम् अब्रवीत् राक्षसश्रेष्ठं भ्रातरं रावणं ततः सो अहं तव भयं घोरं वदात् तस्य दुरात्मनः रामस्य अद्य प्रमार्जामि निर्वैरः हि सुखी भव गर्जन्ति न वृथाशूराः निर्जला इव तोयदाः पश्य सम्पद्यमानं तु गर्जितं युधि कर्मणा न मर्शयन्ति च आत्मानं सम्भावितुम् आत्मना अदर्शयित्वा शूराः तु कर्म कुर्वन्ति दुष्करं विक्लवानां हि अबुद्धीनां राज्ञां पण्डितमानिनां रोचते त्वद्वचः नित्यं कथ्यमानं महोदर युद्धे कापुरुषैः नित्यं भवद्भिः प्रियवादिभिः राजानम् अनुगच्छद्भिः सर्वं कृत्यं विनाशितं राजशेषा कृता लङ्का क्षीणा कोशो बलं हतं राजानम् इमम् आसाद्य सुहृच्चिह्नम् अमित्रकम्
येष निर्यामि अहं युद्धम् उद्यतः शत्रुनिर्जये दुर्नयं भवताम् अद्य समीकर्तुं महाहवे उक्तवतः वाक्यं कुम्भकर्णस्य धीमतः प्रत्युवाच ततो वाक्यं प्रहसन् राक्षसाधिपः महोदरः अयं रामातो परित्रस्तः न संशयः न हि रोचयते तात युद्धविशारद कश्चित् मे त्वत्समो नास्ति सौहृदेन बलेन च गच्छ शत्रुवधाय त्वं कुम्भकर्ण जयाय च शयानः शत्रुनाशार्थं भवान् सम्बोधितः मया अयं हि कालः सुमहान् राक्षसानाम् अरिन्दम सङ्गच्छ शूलमादाय पाशहस्त इव अन्तकः वानरान् राजपुत्रौ च भक्षय आदित्य तेजसौ समालोक्य तु ते रूपं विद्रविष्यन्ति वानराः रामलक्ष्मणयोः चापि हृदये प्रस्फुटिष्यतः एवमुक्त्वा महातेजाः कुम्भकर्णं महाबलं पुनर्जातम् इव आत्मानं मेने राक्षसपुङ्गवः कुम्भकर्णबल अभिज्ञः जानन् तस्य पराक्रमं बभूव मुदितः राजा शशाङ्क इव निर्मलः इत्येवमुक्तः संहृष्टः निर्जगाम महाबलः राज्ञस्थो वचनं श्रुत्वा योद्धुम् उद्यक्तवान् तदा आददे निशितं शूलं वेगात् शत्रुनिबर्हणः सर्वं कालाय सन्दीप्तं तप्तकाञ्चनभूषणम् इन्द्र अशनि समप्रख्यं वज्रप्रतिमगौरवं देवदानवगन्धर्व यक्षपन्नग सूदनं रक्तमाल्य महादामं स्वतश्च उद्गतपावकम् आधाय विपुलं शूलं शत्रुशोणितरञ्जितं कुम्भकर्णः महातेजा रावणं वाक्यमब्रवीत् गमिष्यामि अहम् एकाकी तिष्ठतु इह बलं मम अद्य तान् क्षुदितः क्रुद्धः भक्षयिष्यामि वानरान् कुम्भकर्णवच श्रुत्वा रावणः वाक्यमब्रवीत् सैन्यैः परिवृतो गच्छ शूलमुद्गरपाणिभिः वानराः महात्मानः शूराः सुव्यवसायिनः एकाकिनं प्रमत्तं वा नयेयुः दशनैः क्षयं तस्मात् परमदुर्दर्शः सैन्यैः परिवृतः व्रज रक्षसाम् अहितं सर्वं शत्रुपक्षं निषूदय अथ आसनात् समुत्पत्य स्रजं मणिकृतान्तरम् आबबद्ध महातेजाः कुम्भकर्णस्य रावणः अङ्गदानि अङ्गुलीवेष्टान् वराणि आभरणानि च हारं च शशिशङ्काशम् आबबन्ध महात्मनः दिव्यानि च सुगन्धीनि माल्यधामानि रावणः गात्रेषु सज्जयामास श्रोत्रयोः च अस्य कुण्डले काञ्चन अङ्गदकेयूर निष्काभरणभूषितः कुम्भकर्णः बृहत्कर्णः सुहृतः अग्निरिव आबभौ श्रोणीसूत्रेण महता मेचकेन व्यराजत अमृत उत्पादने नद्धः भुजङ्गेन इव मन्दरः स काञ्चनं वारसकं निवातं विद्युत्प्रभं दीप्तम् इव आत्मभासा आबध्यमानः कवचं रराज सन्ध्या अभ्रसंवीत इव अद्रिराजः सर्व आभरण सर्वाङ्गः शूलपाणिः स राक्षसः कृत उत्साहः नारायण इव आबभौ भ्रातरं सम्परिष्वज्य कृत्वा चापि प्रदक्षिणं प्रणम्य शिरसा तस्मै प्रतस्ते स महाबलः तम् आशीर्भिः प्रशस्ताभिः प्रेषयामास रावणः शङ्खदुन्दुभिर्निर्घोषैः सैन्यश्चापि वरायुधैः अनुजग्मुः महात्मानः रतिनः रतिनाम्बरं सर्पैः उष्ट्रैः करैश्चैव सिंहद्विप मृगद्विजैः अनुजग्मुश्च तं घोरं कुम्भकर्णं महाबलं स पुष्पवर्षैः अवकीर्यमाणः धृत आतपत्रः शूलपाणिः मदोत्कटः शोणितगन्धमत्तः विनिर्ययौ दानव देवशत्रुः पतादयश्च बहवः महानादा महाबलाः अन्वयूराक्षसा भीमाः भीमाक्षाः शस्त्रपाणयः रक्ताक्षाः सुबहुव्यामा नील अञ्जनचयोपमाः शूलान् उद्यम्य खड्गांश्च निशितांश्च परश्वदान् बिन्दिपालांश्च परिगान् गदाश्च मुसलानि च ताळस्कन्दांश्च विपुलान् क्षेपणीयान् दुरासदान्
अथ अन्यत् वपुः आदाय दारुणं घोरदर्शनं निष्पपातमहातेजाः कुम्भकर्णः महाबलः धनुःशतपरिणाहः स षट्शतसमुच्छ्रितः रौद्रः शकटचक्राक्षः महापर्वतसन्निभः सन्निपत्य च रक्षांसि दग्धशैलोपमो महान् कुम्भकर्णः महावक्त्रः प्रहसन्निदम् अब्रवीत् अद्य वानरमुख्यानां तानि यूतानि भागशः निर्दहिष्यामि संक्रुद्धः पतङ्गानिव पावकः न अपराध्यन्ति मे कामं वानराः वनचारिणः जातिः अस्मद्विदानां सा पुर उद्यानविभूषणं पुररोधस्य मूलं तु राघवः सकलक्ष्मणः हते तस्मिन् हतं सर्वं तं वदिष्यामि संयुगे एवं तस्य ब्रुवाणस्य कुम्भकर्णस्य राक्षसाः नादं चक्रुः महाघोरं कम्पयन्त इव अर्णवं तस्य निष्पततः तूर्णं कुम्भकर्णस्य धीमतः बभूव घोररूपाणि निमित्तानि समन्ततः उल्क अशनियुता मेघाः बभूवुः गर्दभ अरुणाः स सागरवना चैव वसुधा सम् अकम्पत घोररूपाः शिवानेदुः सज्ज्वाल कवलैः मुखैः मण्डलानि अपसव्यानि बबन्धुश्च विहङ्गमाः निष्पपात च ग्रद्रः अस्य शूले वै पतिग्रच्छतः प्रास्फुरत् नयनं च अस्य सव्यः बाहु अकम्पत निष्पपात तदा च उल्का ज्वलन्ति भीमनिस्वना आदित्यः निष्प्रभश्च आसीत् न वाति च सुखः अनिलः अचिन्तयन् महा उत्पातान् उदितान् रोमहर्षणान् निर्ययौ कुम्भकर्णः तु कृतान्त बलचोदितः स लङ्घयित्वा प्राकारं पद्भ्यां पर्वतसन्निभः ददर्श अभ्रगरप्रख्यं वानर अनीकम् अद्भुतं ते दृष्ट्वा राक्षसश्रेष्ठं वानराः पर्वतोपमं वायुनुन्ना इव गना ययुः सर्वा दिशस्तदा तद्वानर अनीकम् अतिप्रचण्डं दिशो द्रवत् भिन्नम् इव अब्रजालं स कुम्भकर्णः समवेक्ष्य हर्षात् ननाद भूयः गण आबः ते तस्य घोरं निनदं निशम्य यथा निनादं दिवि वारिदस्य पेतुः धरण्यां बहवः प्लवङ्गाः निकृत्तमूला इव शालवृक्षाः विपुलपरिगवान् स कुम्भकर्णः रिपुनिधनाय विनिसृतो महात्मा कपिगणभयमाददत् सुभीमं प्रभुरिव किङ्करदण्डवान् युगान्ते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे पञ्चषष्टितमः सर्गः सीतारामाभ्यां नमः षष्ठितमः सर्गः स लङ्घयित्वा प्राकारं गिरिकूटोपमो महान् निर्ययौ नगरातोर्णं कुम्भकर्णः महाबलः ननाद च महानादं समुद्रम् अभिनादयन् विजयन्निव निर्गातान् विदमन् इव पर्वतान् तम् अवध्यं मघवता यमेन वरुणेन वा प्रेक्ष्य भीमाक्षम् आयान्तं वानराः विप्रदुद्रुवुः तांस्तु विप्रद्रुतान् दृष्ट्वा राजपुत्रः अङ्गदः अब्रवीत् नलं नीलं गवाक्षं च कुमुदं च महाबलम् आत्मनः तानि विस्मृत्य वीर्याणि अभिजनानि च क्व गच्छत भयत्रस्ताः प्राकृता हरयः यथा साधु सौम्या निवर्तध्वं किं प्राणान् परिरक्षत न अलं युद्धाय वै रक्षः महत्ती इयं विभीषिका महत्तीम् उत्थितां येनां राक्षसानां विभीषिकां विक्रमात् विदमिष्यामः निवर्तध्वं प्लवङ्गमाः कृष्णेन तु समाश्वास्य सङ्गम्य च ततस्ततः वृक्षान् गृहीत्वा हरयः सम्प्रतस्तु रणाजिरे ते निवर्त्य तु संरब्धाः कुम्भकर्णः मनौकसः निजगृः परमक्रुद्धाः स मदा इव कुञ्जराः प्रांशुभिः गिरिशृङ्गैश्च शिलाभिश्च महाबलाः पादपैः पुष्पित अग्रैश्च हन्यमानः न कम्पते तस्य गात्रेषु पतिताः भिद्यन्ते बहवः शिलाः पादपाः पुष्पित अग्राश्च भग्नाः पेतुः महीतले सोऽपि सैन्यानि संक्रुद्धौ वानराणां महोजसा ममन्त परम आयत्तः वनानि अग्निरिव उत्थितः लोहित आर्द्रस्तु बहवः शेरते वानरर्षभाः निरस्ताः पतिता भूमौ ताम्रपुष्पा इव द्रुमाः लङ्घयन्तः प्रधावन्तः वानराः न अवलोकयन् केचित् समुद्रे पतिताः केचित् गगनमास्थिताः वध्यमानस्तु ते वीराः राक्षसेन च लीलया सागरं येन ते तीर्णाः
पता तेन एव दुद्रुवुः ते स्थलानि तदा निम्नं विवर्णवदनाभयात् वृक्षाः वृक्षान् समारूढाः केचित् पर्वतमाश्रिताः ममञ्जुः अर्णवे केचित् गुहाः केचित् समाश्रिताः निपेतुः केचिदपरे कैचित् नैव अवतस्थिरे केचित् भूमौ निपतिताः केचित् सुप्तामृता इव तान् समीक्ष्य अङ्गदः भग्नान् वानरान् इदम् अब्रवीत् अवतिष्ठत युध्यामः निवर्तध्वं प्लवङ्गमाः भग्नानां वः न पश्यामि परिक्रम्य महीमिमां स्थानं सर्वे निवर्तध्वं किं प्राणान् परिरक्षत निरायुधानां क्रमताम् असङ्गगतिपौरुषाः दाराहि उपहसिष्यन्ति स वै गातः सुजीवितां कुलेषु जाताः सर्वे अस्मिन् विस्तीर्णेषु महत्सु च क्व गच्छत भयत्रस्ताः प्राकृता हरयः यथा अनार्याः खलु मद्भीताः त्यक्त्वा वीर्यं प्रदावथ विकथनानि वह यानि भवद्भिः जनसंसदि तानि वह क्वनु यातानि स उदग्राणि हितानि च वीरोः प्रवादाः श्रूयन्ते यस्तु जीवति धिक्कृतः मार्गः सत्पुरुषैः जुष्टः सेव्यतां त्यज्यतां वयं शयामहे वा निहताः पृथिव्याम् अल्पजीविताः प्राप्नुयामः ब्रह्मलोकं दुष्प्रापं च कुयोधिभिः अवाप्नुयामः कीर्तिं वा निहत्वा शत्रुम् आहवे निहताः वीरलोकस्य भोक्ष्यामः वसुवानराः न कुम्भकर्णः काकुस्थं दृष्ट्वा जीवन् गमिष्यति दीप्यमानम् इव आसाद्य पतङ्गः ज्वलनं यथा पलायनेन च उद्दिष्टाः प्राणान् रक्षामहे वयं एकेन बहवः भग्नाः यशो नाशं गमिष्यति एवं ब्रुवाणं तं शूरम् अङ्गदं कनकाङ्गदं द्रवमाणाः ततो वाक्यम् ऊचुः शूरविगर्हितं कृतं नः कदनं घोरं कुम्भकर्णेन रक्षसा न स्थानकालो गच्छामः दयितं जीवितं हि नः एतावदुक्त्वा वचनं सर्वे ते भेजिरे दिशः भीमं भीमाक्षम् आयान्तं दृष्ट्वा वानरयूतपाः द्रवमाणः तु ते वीराः अङ्गदेन बलीस्मुखाः सान्त्वनैः च अनुमानैश्च ततः सर्वे निवर्तिताः प्रहर्षम् उपनीताश्च वालिपुत्रेण धीमता आज्ञाप्रतीक्षाः स्तस्तुः च सर्वे वानरयूतपाः ऋषभशरभमैन्द धूम्रनीलाः कुमुदसुषेण गवाक्ष रम्भताराः द्विविधपनस वायुपुत्रमुख्याः त्वरिततराः अभिमुखं रणं प्रयाताः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे षट्षष्टितमः सर्गः सीतारामाभ्यां नमः सप्तषष्टितमः सर्गः ते निवृत्ता महाकायाः श्रुत्वा अङ्गदवचस्तदा नैष्टिकीं बुद्धिमास्ताय सर्वे सङ्ग्रामकाङ्क्षिणः सम् उदीरितवीर्याः ते सम् आरोपितविक्रमाः पर्यवस्थापिता वाक्यैः अङ्गदेन बलीयसा प्रयाताश्च गताशर्हर्षं मरणे कृतनिश्चयाः चक्रुः सुतुमिलं युद्धं वानराः त्यक्तजीविताः अथ वृक्षान् महाकायाः सानूनि सुमहान्ति च वानराः तूर्णमुद्यम्य कुम्भकर्णम् अभिद्रवन् कुम्भकर्णः सुसंक्रुद्धः गदामुद्यम्य वीर्यवान् दर्शयन् स महाकायः समन्ताद् व्यक्षिपत् रिपून् शतानि सप्त च अष्टौ च सहस्राणि च वानराः प्रकीर्णाः शेरते भूमौ कुम्भकर्णेन ताडिताः षोडश अष्टौ च दश च विंशतिः त्रिंशत् तथैव च परिक्षिप्य च बाहुभ्यां खादन् स परिधावति भक्षयन् वृषसंक्रुद्धः गरुडः पन्नगानिव कृष्णेन च समाश्वस्ताः सङ्गम्य च ततस्ततः वृक्ष अद्रिहस्ताः हरयः तस्तुः सङ्ग्राममूर्धनि ततः पर्वतम् उत्पाट्य द्विविधः प्लवगर्षभः दुद्राव गिरिशृङ्गाभं विलम्ब इव तोयदः तं समुत्पाट्य चिक्षेप कुम्भकर्णाय वानरः तम् अप्राप्य महाकायं तस्य सैन्ये अपतत्ततः ममर्द अश्वान् गजांश्चापि रथांश्चापि गजोत्तमान् तानि च अन्यानि रक्षांसि एवं च अन्यत् गिरेः शिरः तच्छैलवेग अभिहतं हत अश्वं हतसारथिं रक्षसां रुद्रक्लिन्नं बभूव आयोधनं महत् रतिनः वानरेन्द्राणां शरैः कालान्तकोप
सोपमैः शिरांसि नर्दतां जगृहु सहसा भीमनिस्वनाः वानराश्च महात्मानः समुत्पाट्य महाद्रुमान् रथान् अश्वान् गजान् उष्ट्रान् राक्षसान् अभ्यसूदयन् हनुमान् शैलशृङ्गानि शिलाश्च विविधान् द्रुमान् ववर्ष कुम्भकर्णस्य शिरसि अम्बरम् आस्थितः तानि पर्वतशृङ्गानि शूलेन स बिभेदः बभञ्ज वृक्षवर्षं च कुम्भकर्णः महाबलः ततो हरीणां तदनीकमुग्रं दुद्रावशैलं निशितं प्रगृह्य तस्थौ स तस्य आपततः परस्ताद् महीधर अग्रं हनुमान् प्रगृह्य स कुम्भकर्णं कुपितः जगान वेगेन शैलोत्तम भीमकायं संचुक्षुभेतेन तदा अभिभूतः मेद आर्द्रगात्रः रुधिर अवसिक्तः सशूलमाविद्य तडित्प्रकाशं गिरिं यदा प्रज्वलित अग्निशृङ्गं बाह्वान्तरे मारुतिम् आजगान गुहः अचलं क्रौञ्जम् इव उग्रशक्त्या सशूलनिर्भिन्नमहाभुजान्तरः प्रविह्वलः शोणितम् उद्वमन् मुखात् ननाद भीमं हनुमान् महा आहवे युगान्त मेघस्थनित स्वप्न उपमं ततो विनोदुः सहसा प्रहृष्टाः रक्षोगणाः तं व्यथितं समीक्ष्य प्लवङ्गमाः तु व्यथिता भयार्ताः प्रदुद्रुवुः संयति कुम्भकर्णात् ततस्तु नीलः बलवान् पर्यवस्थापयन् बलं विचिक्षेप शैलाग्रं कुम्भकर्णाय धीमते तदा आपतन्तं सम्प्रेक्ष्य मुष्टिनाम् अभिजगानः मुष्टिप्रहार अभिगतं तत्शैलाग्रं व्यशीर्यत स विस्फुलिङ्गं स ज्वालं निपपात महीतले ऋषभः शरभः नीलः गवाक्षः गन्धमादनः पञ्चवानरशार्दूलाः कुम्भकर्णम् उपाद्रवन् शैलैः वृक्षैः तलैः पादैः मुष्टिभिश्च महाबलाः कुम्भकर्णं महाकायं निजगणुः सर्वतो युधि स्पर्शानिव महाप्रहारान् स्थान् वेदयानः न विव्यते ऋषभं तो महावेगं बाहुभ्यां परिशस्वजे कुम्भकर्णभुजाभ्यां तो पीडितः वानरऋषभः निपपात ऋषभः भीमः प्रमुख आगत शोणितः मुष्टिना शरभं हत्वा जानुना नीलमाहवे आजगान गवाक्षं तो तलेन इन्द्ररिपुः तदा पादेन अभ्यहनत् क्रुद्धः तरसा गन्धमादनं दत्तप्रहारव्यथिताः मुमुः शोणित उच्छिताः निपेतुः ते मेदिन्यां निकृत्ता इव किंशुकाः तेषु वानरमुख्येषु पातितेषु महात्मसु वानराणां सहस्राणि कुम्भकर्णं प्रदुद्रुवुः तं शैलमिव शैलाभाः सर्वे तु प्लवगर्षभाः सम् आरुह्य सम् उत्पत्ति ददंशुः च महाबलाः तं नकैः दशनैश्चापि मुष्टिभिः बाहुभिः तथा कुम्भकर्णं महाबाहुं निजग्नुः प्लवगर्षवाः स वानरसहस्रैस्तु विचितः पर्वतोपमः रराजराक्षसव्याघ्रः गिरिः आत्मरुहैः इव बाहुभ्यां वानरान् सर्वान् प्रगृह्य स महाबलः भक्षयामास संक्रुद्धः गरुडः पन्नगानिव प्रक्षिप्ताः कुम्भकर्णेन वक्त्रे पातालसन्निवे नासापुटाभ्यां सञ्जग्मुः कर्णाभ्यां चैव वानराः भक्षयन् वृषसंक्रुद्धः हरीन् पर्वतसन्निभः बभञ्ज वानरान् सर्वान् संक्रुद्धः राक्षसोत्तमः मांसशोणितसङ्क्लेदां कुर्वन् भूमिं स राक्षसः चचार हरिसैन्येषु कालाग्निरिव मूर्छितः वज्रहस्तः यथा शक्रः पाशहस्त इव अन्तकः शूलहस्तः बभौ युद्धे कुम्भकर्णः महाबलः यथा शुष्कानि अरण्यानि ग्रीष्मे दहति पावकः तथा वानरसैन्यानि कुम्भकर्णः ददाहस ततस्ते वद्यमानाः तु हतयूताः प्लवङ्गमाः वानराभयसंविघ्नाः विनेदुः विकृतैश्वरैः अनेकशः वद्यमानाः कुम्भकर्णेन वानराः राघवं शरणं जग्मुः व्यथिता भिन्नचेतसः प्रभग्नान् वानरान् दृष्ट्वा हस्त आत्मजात्मजः अभ्यधावत वेगेन कुम्भकर्णं महाहवे शैलशृङ्गं महद्गृह्य वीनदन् स मुहुर्मुहुः त्रासयन् राक्षसान् सर्वान् कुम्भकर्णपद अनुगान् चिक्षेप शैलशिखरं कुम्भकर्णस्य मूर्धनि स तेन अभिगतः मूर्धनि शैलेन इन्द्ररिपुः तदा कुम्भकर्णः प्रज्ज्वालक्रोधेन महता तदा सो अभ्यधावत वेगेन वालिपुत्रम् अमर्शनः कुम्भकर्णः महानादः त्रासयन् सर्ववानरान् शूलं ससर्ज वैरोषाद अंगदेतु महाबलः तद आपतन्तं बलवान् युद्धमार्ग विशारदः लाघवात् मोक्षयामास बलवान् वानरऋषभः उत्पत्त्या च एनं तरसा तलेन उरसि अताडयत् तेन अभिगतः कोपात्
प्रमुमोह अचलोपमः स लब्धसज्ञः अतिबलः मुष्टिं सङ्गृह्य राक्षसः अपहस्तेन चिक्षेप विसज्ञः सपपातः तस्मिन् प्लवगशार्दूले विसज्ञे पतिते भुवि तच्छूलं समुपादाय सुग्रीवम् अभिदुद्रुवे तम् आपतन्तं सम्प्रेक्ष्य कुम्भकर्णं महाबलम् उत्पपात तदा वीरः स सुग्रीवः वानराधिपः स पर्वताग्रम् उत्क्षिप्य आविद्य महाकपिः अभिदुद्राव वेगेन कुम्भकर्णं महाबलम् तमापतन्तं सम्प्रेक्ष्य कुम्भकर्णः प्लवङ्गमं तस्थौ विवृत्त सर्वाङ्गः वानरेन्द्रस्य सम्मुखः कपिशोणितदिग्धाङ्गं भक्षयन्तं महाकपीन् कुम्भकर्णं स्थितं दृष्ट्वा सुग्रीवः वाक्यमब्रवीत् पतिताश्च त्वया वीराः कृतं कर्मसु दुष्करं भक्षितानि च सैन्यानि प्राप्तं ते परमं यशः त्यज तद्वानर अनेकं प्राकृतैः किं करिष्यसि सहस्व एकं निपातं मे पर्वतस्य अस्य राक्षस तद्वाक्यं हरिराजस्य सत्व धैर्यसमन्वितं श्रुत्वा राक्षसशार्दूलः कुम्भकर्णः अब्रवीत्वचः प्रजापतेः तु पौत्रः त्वं तथा एव रुक्षरजः सुतः धृतिपौरुषसम्पन्नः तस्मात् गर्जसि वानर स कुम्भकर्णस्य वचो निशम्य व्याविध्यशैलं सहसा मुमोच तेन अजगान उरसि कुम्भकर्णं शैलेन वज्र अशनि सन्निभेन तच्छैलशृङ्गं सहसा विभिन्नं भुजान्तरे तस्य तदा विशाले ततो विषेदुः सहसा प्लवङ्गाः रक्षोगणश्चापि मुदा विनेदुः स शैलशृङ्ग अभिहतः चुकोप ननादरोषाच्च विवृत्य वक्त्रं व्याविद्यशूलं स तडित्प्रकाशं चिक्षेप हरिरुच्छ पतेः वदाय तत्कुम्भकर्णस्य भुजप्रणुन्नं शूलं शितं काञ्चन धामयष्टिं क्षिप्रं समुत्पत्य निगृह्य दोर्भ्यां भवञ्जवेगेन सुतो अनिलस्य कृतंबारसहस्रस्य शूलं कालाय सम्मगत भवञ्जजानुमारोप्य तदा कृष्टप्लवङ्गमः शूलं भग्नं हनुमता दृष्ट्वा वानरवाहिनी हृष्टाननाद बहुशः सर्वतश्चापि दुद्रुवे बभूव अथ परित्रस्तः राक्षसः विमुखो अभवत् सिंहनादं च तय चक्रुः प्रकृष्टा वनकोचराः आरुतिं पूजयान् चक्रुः दृष्ट्वा शूलं तथागतं स तत्तदा भग्नमवेक्ष्य शूलं चुकोपरक्षोऽधिपतिः महात्मा उत्पाट्य लङ्का मलयाथ सशृङ्गं जगान सुग्रीवम् उपेत्य तेन स शैलशृङ्ग अभिहतः विसज्ञः पपात भूमौ युधि वानरेन्द्रः तं वीक्ष्य भूमौ पतितं विसज्ञं नेदुः प्रकृष्टाः युधियातु दानाः सम अभ्युपेत्य अद्भुतघोरवीर्यं स कुम्भकर्णः युधि वानरेन्द्रं जहार सुग्रीवम् अभिप्रगृह्य यथा अनिलः मेघमिव प्रचण्डः स तं महामेघनिकाशरूपम् उत्पाट्य गच्छन् युधि कुम्भकर्णः रराजमेरुप्रतिमानरूपः मेरुः यथा उत्सृतघोरशृङ्गः ततस्तमाधाय जगाम वीरः संस्तूयमानः युधिराक्षसेन्द्रः शृण्वन्निनादं त्रिदिवालयानां प्लवङ्गराजग्रह विस्मितानां ततस्तमाधाय तदा समेने हरीन्द्रम् इन्द्रोपमम् इन्द्रवीर्यः अस्मिन् हते सर्वमिदं हतं स्यात् स राघवं सैन्यम् इति इन्द्रशत्रुः विद्रुतां वाहिनीं दृष्ट्वा वानराणाम् इतस्ततः कुम्भकर्णेन सुग्रीवं गृहीतं चापि वानरं हनुमान् चिन्तयामास मतिमान् मारुतात्मजः एवं गृहीते सुग्रीवे किं कर्तव्यं मया भवेत् यद्धि न्यायं मया कर्तुं तत् करिष्यामि असंशयं भूत्वा पर्वतसंकाशः नाशयिष्यामि राक्षसं मया हते संयति कुम्भकर्णे महाबले मुष्टिविशीर्णदेहे विमोचिते वानरपार्थिवे च भवन्तु हृष्टाः प्लवगाः समग्राः अथवा स्वयम् अपि एष मोक्षं प्राप्स्यति वानरः गृहीतो अयं यदि भवेत् त्रिदशैः स असुर उरगैः मन्येन तावद् आत्मानं बुध्यते वानराधिपः शैलप्रहार अभिगतः कुम्भकर्णेन संयुगे अयं मुहूर्तात् सुग्रीवः लब्धसज्ञः महाहवे आत्मनः वानराणां च यत्पत्यं तत्करिष्यति मया तु मोक्षितस्य अस्य सुग्रीवस्य महात्मनः अप्रीतिश्च भवेत् कष्टा कीर्तिनाशश्च शाश्वतः तस्मात् मुहूर्तं काङ्क्षिष्ये विक्रममोक्षितस्य तु भिन्नं च वानर अनीकं तावद् आश्वासयामि अहम् इत्येवं चिन्तयित्वा अथ हनुमान् मारुतात्मजः भूयः संस्तम्भयामास वानराणां महोचमो स कुम्भकर्णः विवेश लङ्कां स्फुरन्तमाधाय महाहरिं तं विमानचर्यागृह
गोपुरस्थैः पुष्प अग्रयवर्षैः अभिपूज्यमानः लाजागन्ध उदवर्षैस्तु शोच्यमानः शनैः शनैः राजवीत्यास्तु शीतत्वात् संज्ञा प्राप महाबलः ततः स संज्ञामुपलभ्य कृच्छ्रात् बलीयसः तस्य भुजान्तरस्थः अवेक्षमाणः पुरराजमार्गं विचिन्तयामास मुहुः महात्मा एवं गृहीतेन कथं नु नाम शक्यं मया सम्प्रति कर्तुमद्य तथा करिष्यामि यथा हरिणां भविष्यति इष्टं च हितं च कार्यं ततः कराग्रैः सहसा समेत्य राजा हरिणाम् अमरेन्द्रशत्रोः करैश्च कर्णौ दशनैश्च नासां ददंशपादैः विददार पार्श्वी स कुम्भकर्णः कृतकर्णनासौ विदारितः तेन रदैः नखैश्च रोषाभिभूतः क्षतच आर्द्रगात्रः सुग्रीवम् आविद्य पिपेश भूमौ स भूतले भीमबल अभिपिष्टः सुरारिभिः तैः अभिगण्यमानः जगामकं कन्दुकवज्जवेन पुनश्च रामेण सम् आजगाम कर्णनासाविहीनः तु कुम्भकर्णो महाबलः रराज शोणित उत्सिक्तः गिरिः प्रस्रवणैरिव शोणितार्द्रः महाकायः राक्षसः भीमदर्शनः युद्धाय अभिमुखः भूयः मनश्चक्रेशाचरः अमर्षत् शोणित उद्घारी शुशुभे रावण अनुजः नील अञ्जनचयप्रख्यः संसन्द्य इव तोयदः गते च तस्मिन् सुरराजशत्रुः क्रोधात् प्रदुद्रावरणाय भूयः अनायुधः अस्मि इति विचिन्त्य रौद्रः घोरं तदा मुद्गरम् आससाद ततः स पूर्याः सहसा महोजा निष्क्रम्य तद्वानरसैन्यम् उग्रं बभक्षरक्षः युधि कुम्भकर्णः प्रजायुगान्त अग्निरिव प्रवृद्धः बुभुक्षितः शोणितमांसग्रध्नुः प्रविश्य तद्वानरसैन्यमुग्रं चकादरक्षांसि हरीन् पिशाचान् रुक्षांशमोहाद् युधि कुम्भकर्णः यतैव मृत्युः हरते युगान्ते स भक्षयामास हरिं च मुख्यान् एकं द्वौ त्रीन् बहून् क्रुद्धः वानरान् सह राक्षसैः समादाय एकहस्तेन प्रचिक्षेप त्वरन्मुखे प्रस्रवंस्तदा मेधः शोणितं च महाबलः वद्यमानः नगेन्द्र अग्रैः भक्षयामास वानरान् ते भक्ष्यमाणाः हरयः रामं जग्मुः तथा गतिं कुम्भकर्णः भृशं क्रुद्धः कपीं खादन् प्रधावति शतानि सप्त च अष्टौ च विंशति त्रिंशत् तथैव च सम्परिष्वज्य बाहुभ्यां खादन् विपरिधावति मेधोवसा शोणित दिग्धगात्रः कर्णावसक्तगति ग्रथित आन्त्रमालः ववर्षशूलानि सुतीक्ष्णदंश्रः कालो युगान्तस्थ इव प्रवृद्धः तस्मिन् काले सुमित्रायाः पुत्र परबलार्दनः चकार लक्ष्मणः क्रुद्धः युद्धं परपुरञ्जयः स कुम्भकर्णस्य शरान् शरीरे सप्तवीर्यवान् निचकान् आददे च अन्यान् विससर्ज स लक्ष्मणः पीड्यमानः तदास्त्रं तो विशेषं तत्स राक्षसः ततश्चुकोप बलवान् सुमित्रानन्दवर्धनः अथ अस्य कवचं शुभ्रं जाम्बूनदमयं शुभं प्रच्छादयामास शरैः सन्ध्या अभ्रमिव मारुतः नीलाञ्जनचयप्रख्यः शरैः काञ्चनभूषणैः आपीड्यमानः शुशुभे मेघैः सूर्यैव अंशुमान् ततः स राक्षसः भीमः सुमित्रानन्दवर्धनं स अवज्ञं एव प्रोवाच वाक्यं मेघ ओगनिस्वनः अन्तकस्य अपि अकष्टेन युधि जेतारमाहवे युध्यता माम् अभीतेन ख्यापिता वीरता त्वया प्रगृहीत आयुधस्य इह मृत्योः इव महामृदे तिष्ठन्नपि अग्रतः पूज्यः किमु युद्धप्रदायकः ऐरावतं समारूढः वृतः सर्व अमरैः प्रभुः नैव शक्नोपि समरे स्थितपूर्वं कदाचन अद्य त्वया अहं सौमित्रे बालेन अपि पराक्रमैः तोषितः गन्तुमिच्छामि त्वाम् अनुज्ञाप्य राघवम् यत्तु वीर्यबल उत्साहैः तोषितः अहं रणे त्वया राममेव
एकम् इच्छामि हन्तुं यस्मिन् हते हतं रामे मया अत्र निहते ये अन्ये स्थास्यन्ति संयुगे तानहं योधयिष्यामि स्वबलेन प्रमाथिना इत्युक्तवाक्यं तद्रक्षकः प्रोवाच स्तुतिसंहितं मृदे घोरतरं वाक्यं सौमित्रिः प्रहसन्निव यस्त्वं शक्रादिभिः देवैः असह्यः प्राप्य पौरुषं तत्स्वयं न अन्यथा वीर दृष्टः ते अद्य पराक्रमः एष दाशरथी रामः तिष्ठति अद्रिरिव अचलः इति श्रुत्वा हि अनादृत्य लक्ष्मणं सनिशाचरः अतिक्रम्य च सौमित्रिं कुम्भकर्णः महाबलः राममेव अभिदुद्राव कम्पयन्निव मेदिनीम् अत दाशरथी रामः रौद्रम् अस्त्रं प्रयोजयन् कुम्भकर्णस्य हृदये ससर्ज निशितान् शरान् तस्य रामेण विद्धस्य सहसा अभिप्रदावतः अङ्गारमिश्राः क्रुद्धस्य मुखात् निश्चेरुः अर्चिषः रामास्त्रविद्धः घोरं वै नर्दन् राक्षसपुङ्गवः अभ्यदावत सुसंक्रुद्धः हरीन् विद्रावयन् रणे तस्य उरसि निमग्नाः ते शराः बर्हिणवाससः हस्ता च अस्य परिभ्रष्टा गदा च ऊर्व्यां पपातः आयुधानि च सर्वाणि विप्रकीर्यन्त भूधले स निरायुधम् आत्मानं यदा मेने महाबलः मुष्टिभ्यां च कराभ्यां च चकार कदनं मखत् स बाणैः अतिविद्ध अङ्गः शतजेन समुच्चितः रुधिरं परिशुश्राव गिरिः प्रस्रवणं यथा स तीव्रेण च कोपेन रुधिरेण च मूर्छितः वानरान् राक्षसान् ऋक्षान् खादन् स परिधावति अतः शृङ्गं समाविद्य भीमं भीमपराक्रमः चिक्षेप राममुद्दिश्य बलवानन्तकोपमः अप्राप्तम् अन्तरा रामः सप्तभिः तम् अजिग्मगैः चिच्छेदगिरिशृङ्गं तं पुनः सन्ध्याय कार्मुकं ततस्तु रामः धर्मात्मा तस्य शृङ्गं महत्तदा शरैः काञ्चनचित्राङ्गैः चिच्छेद भरत अग्रजः तन्मेरुशिखर आकारं द्योतमानम् इव श्रिया द्वेषते वानराणां च पतवानम् अपातयत् तस्मिन् काले स धर्मात्मा लक्ष्मणः रामम् अब्रवीत् कुम्भकर्णवधे युक्तः योगान् परिमृशन् बहून् नैव अयं वानरान् राजन् न विजानाति राक्षसान् मत्तः शोणितगन्धेन स्वान् पराश्चैव खादति साधु एनम् अधिरोहन्तु सर्वतो वानरशवाः यूतभाश्च यथा मुख्यः तिष्ठन्तु अस्मिन् समन्ततः अद्य अयं दुर्मतिः काले गुरुवारप्रपीडितः प्रचरन् राक्षसः भूमौ न अन्यान् कन्यात् प्लवङ्गमान् तस्य तद्वचनं श्रुत्वा राजपुत्रस्य धीमतः ते समारुरुष्टाः कुम्भकर्णं महाबलाः कुम्भकर्णः तु संक्रुद्धः समारूढः प्लवङ्गमैः व्यधूनयत्तान् वेगेन दुष्टहस्तीव हस्तिपान् तान् दृष्ट्वा निर्दुतान् रामः रुष्टः अयमिति राक्षसं समुत्पपात वेगेन धनुरुत्तमम् आददे क्रोधरक्तेक्षणः धीरः निर्दहन्निव चक्षुषा राघवः राक्षसं वेगात् अभिदुद्राव वेगितः यूतपान् हर्षयन् सर्वान् कुम्भकर्णबलार्दितान् स चापमादाय भुजङ्गकल्पं दृढज्यम् उग्रं तपनीयचित्रं हरीन् समाश्वास्य समुत्पपात रामः निबद्ध उत्तमतूणबाणः स वानरगणैः तैस्तु वृतः परमदुर्जयैः लक्ष्मण अनुचरः वीरः सम्प्रतस्ते महाबलः स ददर्श महात्मानं किरीटिनम् अरिन्दमं शोणित आप्लुतरक्षाक्षं कुम्भकर्णं महाबलः सर्वान् सम् अभिधावन्तं यथारुष्टं दिशागजं मार्गमाणं हरिं क्रुद्धं राक्षसैः परिवारितं विन्द्यमन्दरसङ्काशं काञ्चन अङ्गदभूषणं स्रवन्तं रुधिरं वक्त्रात् वर्षमेघमिव उत्थितं जिह्वया परिलिह्यन्तं सृक्किणी शोणित उच्चिते मृद्गन्धं वानरनीकं कालान्तक यमोपमं तं दृष्ट्वा राक्षसश्रेष्ठं प्रदीप्त अनलवर्चसं विस्फारयामास तदा कार्मुकं पुरुषर्षभः तस्य चापनिर्घोषात् कुपितः राक्षसर्षभः अमृष्यमाणः तं घोषम् अभिदुद्राव राघवं ततस्तु वाद उद्धूतमेघकल्पं भुजङ्गराज उत्तमभोगबाहुः तमापतन्तं धरणीधर आभम् उवाच रामः युधि कुम्भकर्णम् आगच्छ रक्षोदिपमाविषादम् अवस्थितो अहं प्रगृहीतचापः अवेहि मां राक्षसवंशनाशनं यस्त्वं मुहूर्ताद् भविता विचेताः रामो अयमिति विज्ञाय जहास विकृतस्वनम् अभ्यधावत संक्रुद्धः हरीन् विद्रावयन् रणे
धारयन्निव सर्वेषां हृदयानि मनोकसां प्रहस्य विकृतं भीमं स मेघस्तनितोपमं कुम्भकर्णः महातेजा राघवं वाक्यमब्रवीत् न अहं विराधः विज्ञेयः न कबन्धः करो न च न वाली न च मारीचः कुम्भकर्णः समागतः पश्य मे मुद्गरं भीमं सर्वं कालाय सम्मगत अनेन निर्जिता देवाः दानवाश्च पुरामया विकर्णनास इति मां न अवज्ञातुं त्वमर्हसि स्वल्प अपि हि न मे पीडा कर्णनासा विनाशनात् दर्शय इक्ष्वाकुशार्दूल वीर्यं गात्रेषु मे अनघ ततस्त्वां भक्षयिष्यामि दृष्टपौरुषविक्रमं स कुम्भकर्णस्य वचो निशम्य रामः सुपुङ्कान् विससर्जबाणान् तैः आहतः वज्रसमवे प्रवेगैः न चुक्षुभे न व्यतते सुरारिः यैः सायकैः सालवरानि कृताः बाली हतः वानरपुङ्गवश्च ते कुम्भकर्णस्य तदा शरीरं वज्रोपमा न व्यतयां प्रचक्रुः स वारिदारा इव सायकांस्तान् पिबन् शरीरेण महेन्द्रशत्रुः जगान रामस्य शरप्रवेगं व्याविद्यतं मुद्गरम् उग्रवेगं ततस्तु रक्षः शतज अनुलिप्तं वित्रासनं देवमहाचमूनां व्याविद्यतं मुद्गरम् उग्रवेगं विद्रावयामास चमूं हरिणां वायव्यमादाव्य ततो अपर अस्त्रं रामः प्रचिक्षेप निशाचराय समुद्गरं तेन जहार बाहुं सकृत्तबाहुः तुमुलं ननाद स तस्य बाहुः गिरिशृङ्गकल्पः समुद्गरः राघवबाणकृत्तः पपात तस्मिन् हरिराजसैन्ये जगानतां वानरवाहिनीं च ते वानराः भग्नहत अवशेषाः पर्यन्तमाश्रित्य तदा विषण्णाः प्रपीडित अङ्गाः ददृशुः सुघोरं नरेन्द्ररक्षोदिपसन्निपातं स कुम्भकर्णः अस्त्रनिकृत्तबाहुः महा असिकृत्त अग्र इव अचलेन्द्रः उत्पाटयामास करेण वृक्षं ततो अभिदुद्रावरणे नरेन्द्रं तं तस्य बाहुं सकतालवृक्षं समुद्यतं पन्नगभोगकल्पम् ऐन्द्रास्त्रयुक्तेन जगान रामः बाणेन जाम्बून चित्रितेन स कुम्भकर्णस्य भुजो निकृत्तः पपादभूमौ गिरिसन्निकाशः विचेष्टमानः निजगान वृक्षान् शैलान् शिलावानरराक्षसांश्च तं छिन्नबाहुं समवेक्ष्य रामः समापतन्तं सहसा नदन्तं दौ अर्धचन्द्रौ निशितौ प्रगृह्य चिच्छेदपादौ युधिराक्षसस्य तौ तस्य पादौ प्रदिशः दिशश्च गिरे गुहाश्चैव महार्णवं च लङ्कां च सेनां कपिराक्षसानां विनादयन्तौ विनिपेततुः च बाहुः विनिकृत्तपादः विधार्य वक्त्रं बडवामुख आभं दुद्रावरामं सहसा अभिगर्जन् राहुः यथा चन्द्रमिव अन्तरिक्षे अपूरयत्तस्य मुखं शिताग्रैः रामः शरैः हेमपिनद्दपुङ्कैः सम्पूर्णवक्त्रः न शशाक वक्तुं चुकूज कृष्णेन मुमूर्च चापि अथ आददे सूर्यं मरीचिकल्पं स ब्रह्मदण्ड अन्तककालकल्पम् अरिष्टमैन्द्रं निश्चितं सुपुङ्कं रामः शरं मारुततुल्यवेगं तं वज्रजाम्बूनदचारुपुङ्कं प्रदीप्तसूर्यज्वलनप्रकाशं महेन्द्रवज्र अशनितुल्यवेगं रामः प्रचिक्षेप निशाचरस्य स सायकः राघवबाहुचोदितः दिशस्वभासात् दश सम्प्रकाशयन् विदूम वैश्वानर भीमदर्शनः जगाम शक्र अशनि भीम विक्रमः स तत्महापर्वतकूटसन्निभं सुवृत्तदंश्रं चलचारुकुण्डलं चकर्तरक्षोधिपतेः शिरस्तदा यथैव वृत्रस्य पुरा पुरन्दरः कुम्भकर्णशिरोभाति कुण्डलालङ्कृतं महत् आदित्ये अभ्युदिते रात्रौ मध्यस्थ इव चन्द्रमाः तद्रामबाण अभिगतं बभात रक्षशिरगपर्वतसन्निकाशं भभञ्ज चर्याग्रहगोपुराणि प्रकारम् उच्चं तम् अपातयच्च तच्च अतिकायं हिमवत्प्रकाशं रक्षस्तदातोय निदौपपात ग्राहान् परान् मीनवरान् भुजङ्गमान् ममर्दभूमिं च तथा विवेश तस्मिन् हते ब्राह्मणदेवशत्रौ महाबले संयति कुम्भकर्णे चचाल भूमिधराश्च सर्वे
हर्षा च देवाः तुमुलं प्रणेदुः ततस्तु देवर्षि महर्षि पन्नगाः सुराश्च भूतानि सुपर्णगुह्यकाः स यच्च गन्धर्वगणा नभोगताः प्रहर्षिता रामपराक्रमेण ततस्तु ते तस्य वदेन भूरिणा मनस्सिनः नैऋतराजबान्धवाः विनेदुः उच्चैः व्यतितारगूत्तमं हरिं समीक्ष्य एव यथा मतङ्गजाः स देवलोकस्य तमो निहत्य सूर्यो यथा राकुमुखात् विमुक्तः तथा व्यभासीत् हरिसैन्यमध्ये निहत्य राम युधि कुम्भकर्णं प्रहर्षमीयुः बहवश्च वानराः प्रबुद्धपद्मप्रतिमैः इव आननैः अपूजयन् राघवम् इष्टभागिनं हते रिपौ भीमबले नृपात्मजं स कुम्भकर्णं सुरसैन्यमर्दनं महत्सु युद्धेषु कदाचन अजितं ननन्दहत्वा भरताग्रजः रणे महासुरं वृत्रम् इव अमर अधिपः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे सप्तषष्टितमः सर्गः सीतारामाभ्यां नमः। अष्टषष्टितमः सर्गः कुम्भकर्णं हतं दृष्ट्वा राघवेण महात्मना राक्षसेन्द्राय रावणाय निवेदयन् राजन् स कालसङ्काशः संयुक्तः कालकर्मणा विद्राव्यमानरीं सेना भक्षयित्वा च वानरान् प्रतपित्वा मुहूर्तं तु प्रशान्तः रामतेजसा कायेन अर्धप्रविष्टेन समुद्रं भीमदर्शनं निकृत्तनासा कर्णेन विच्छरद् रुधिरेण च रुद्ध्वा द्वारं शरीरेण लङ्कायाः पर्वतोपमः कुम्भकर्णः तव भ्राता काकुस्थ शरपीडितः अगण्डभूतः विवृतः दावदग्ध इव द्रुमः श्रुत्वा विनिहितं संख्ये कुम्भकर्णं महाबलं रावणः शोकसन्तप्तः मुमोह च पपात च पितृव्यं निहतं श्रुत्वा देवान्तक नरान्तकौ त्रिशिराश्च अधिकायश्च रुरुदुः शोकपीडिताः भ्रातरं निहतं श्रुत्वा रामेण अक्लिष्टकर्मणा महोदर महापार्श्व शोक आक्रान्तौ बभूवतुः ततः कृष्ण समासाद्य सज्ञां राक्षसपुङ्गवः कुम्भकर्णवदादीनः विललाप आकुल इन्द्रियः हा वीर रिपुदर्पघ्न कुम्भकर्ण महाबल त्वं मां विहाय वै दैवात् यातो असि यमसाधन मम शल्यम् अनुद्धृत्य बान्धवानां महाबल शत्रुसैन्यं प्रताप्य एकः क्व मां सन्त्यज्य गच्छसि इदानीं खलु अहं नास्मि यस्य मे पतितो भुजः दक्षिणः अयं समाश्रित्य न बिभेमि सुरासुरान् कथम् एवं विधः वीरः देवदानवदर्पः कालाग्निप्रतिमः हि अद्य राघवेण रणे हतः यस्य ते वज्रनिष्पेषः न कुर्याद् व्यसनं सदा स कथं रामबाणार्थः प्रसुप्तो असि महीतले एते देवगणाः सार्धं ऋषिभिः गगने स्थिताः निहतं त्वां रणे दृष्ट्वा निनदन्ति प्रहर्षिताः ध्रुवम् अद्य एव संहृष्टाः लब्धलक्षाः प्लवङ्गमाः आरोक्षयन्ति इह दुर्गाणि लङ्काद्वाराणि सर्वशः राज्येन नास्ति मे कार्यं किं करिष्यामि सीतया कुम्भकर्णविहीनस्य जीविते नास्ति मे मतिः यदि अहं भ्रातृहन्तारं न हन्मि युधि राघवं ननु मे मरणं श्रेयः न च इदं व्यर्थजीवितम् अद्य एव तं गमिष्यामि देशं यत्र अनुजः मम न हि भ्रातॄन् सम् उत्सृज्य क्षणं जीवितुमुत्सहे देवा हि मां हसिष्यन्ति दृष्ट्वा पूर्व अपकारिणं कथम् इन्द्रं जयिष्यामि कुम्भकर्ण हते त्वयि तद् इदं माम् अनुप्राप्तं विभीषणवचश्रुवं यद् अज्ञानात् मया तस्य न गृहीतं महात्मनः विभीषणवचस्तावत् कुम्भकर्णप्रकस्तयोः विनाशः अयं समुत्पन्नः मां व्रीडयति दारुणः तस्य अयं कर्मणः प्राप्तः विपाकः मम शोकदः यन्मया धार्मिकः श्रीमान् स निरस्तः विभीषणः इति बहुविधम् आकुल अन्तरात्मा कृपणम् अतीव विलप्य कुम्भकर्णं न्यपतत् अपि दशाननः वृषार्थः तम अनुजम इंद्ररिपुं हतं विदित्वा इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे अष्टषष्टितमः सर्गः सीतारामाभ्यां नमः। 69तमः सर्गः एवं विलपमानस्य रावणस्य दुरात्मनः श्रुत्वा शोक अभिभूतस्य त्रिशिरा वाक्यमब्रवीत् एवमेव महावीर्यः हतः नः तात मध्यमः
न तु सत्पुरुषा राजन् विलपन्ति यथा भवान् नूनं त्रिभुवनस्यापि पर्याप्तः त्वम् असि प्रभो स कस्मात् प्राकृत इव शोचसि आत्मानम् ईदृशं ब्रह्मदत्तास्ति ते शक्तिः कवचं सायकः धनुः सहस्रकरसंयुक्तः रथः मेघसमस्वनः त्वया असकृद्धि शस्त्रेण विशस्ता देवदानवाः स सर्व आयुधसम्पन्नः राघवं शास्तुमर्हसि कामं तिष्ठ महाराज निर्गमिष्यामि अहं रणे उद्धरिष्यामि ते शत्रून् गरुडपन्नगान् इव शम्बरः देवराजेन नरकः विष्णुना यथा तथा अद्य शयिता रामः मया युधे निपातितः श्रुत्वा त्रिशिरसः वाक्यं रावणः राक्षसाधिपः पुनर्जातम् इव आत्मानं मन्यते कालचोदितः श्रुत्वा त्रिशिरसः वाक्यं देवान्तक नरान्तकौ अधिकायश्च तेजस्वी बभूवुः युद्धहर्षिताः ततो अहम् इत्येवम् गर्जन्तः नैऋतर्षभाः रावणस्य सुता वीराः शक्रतुल्यपराक्रमाः अन्तरिक्षगताः सर्वे मायाविशारदाः सर्वे त्रिदशदर्पघ्नाः सर्वे समरदुर्मदाः सर्वे सुबलसम्पन्नाः सर्वे विस्तीर्णकीर्तयः सर्वे समरमासाद्य न श्रूयन्ते स्म निर्जिताः देवैः अपि स गन्धर्वैः स किन्नरमहाउरगैः सर्वे अस्त्रविदुषः वीराः सर्वे युद्धविशारदाः सर्वे प्रवरविज्ञानाः सर्वे लब्धवराः तथा स तैः तथा भास्करतुल्यवर्चसैः सुतैः वृतः शत्रुबलश्रिया अर्दनैः रराजराजा मघवान् यथा अमरैः वृतः महान् दानवदर्पनाशनैः सपुत्रान् सम्परिष्वज्य भूषयित्वा तु भूषणैः आशीर्भिः च प्रशस्ताभिः प्रेषयामास वैरणे युद्धोन्मत्तं च मत्तं च भ्रातरौ चापि रावणः रक्षणार्थं कुमाराणां प्रेषयामास संयुगे ते अभिवाद्य महात्मानं रावणं रोकरावणं कृत्वा प्रदक्षिणं चैव महाकायाः प्रतस्थिरे सर्वौषधीभिः गन्धैश्च समालभ्य महाबलाः निर्जग्मुः नैऋतश्रेष्ठाः षड् एते सिद्धकाङ्क्षिणः त्रिशिरश्च अतिकायश्च देवान्तकनरान्तकौ महोदरमहापार्श्वौ निर्जग्मुः कालचोदिताः ततः सुदर्शनं नागं नीलजीमूतसन्निभम् ऐरावतकुले जातमारुरोह महोदरः सर्व आयुधसमायुक्तः तूणीभिः च अपि अलङ्कृतः रराजगजमास्ताय सविता इव अस्तमूर्धनि हयोत्तमसमायुक्तं सर्वायुधसमाकुलम् आरुरोहरथश्रेष्ठं रावणात्मजः त्रिशिरारथमास्ताय वीरराजधनुर्धरः स विद्युत् उल्कः सज्ज्वाल स इन्द्रचाप इव अम्बुदः त्रिभिः किरीटैः त्रिशिराः शुशुभे स रथोत्तमे हिमवानिव शैलेन्द्रः त्रिभिः काञ्चनपर्वतैः अतिकायः अतितेजस्वी राक्षसेन्द्रसुतस्तदा आरुरोहय रथश्रेष्ठं श्रेष्ठः सर्वधनुष्मतां सुचक्राक्षं सुसंयुक्तं अनुकर्षं सुकुबरं तूणीबाण आसनैः दीप्तं प्रास असि परिगाकुलं स काञ्चन विचित्रेण किरीटेन विराजता भूषणैश्च बभौ मेरुः प्रभाभिः इव भासयन् सरराजरथे तस्मिन् राजसूनुः महाबलः वृतः नैऋतशार्दूलैः वज्रपाणिरिव अमरैः हयमुच्चैश्रवप्रख्यं श्वेतं कनकभूषणं मनोजवं महाकायम् आरुरोहनरान्तकः गृहीत्वा प्रासमुल्काभं वीरराजनरान्तकः शक्तिवादाय तेजस्वी गुहः शिखिगतो यथा देवान्तकसमादाय परिगं हेमभूषणं परिगृह्य गिरिं दोर्भ्यां वपुः विष्णोः विडम्बयन् महापार्श्वः महातेजा गदमादाय वीर्यवान् वीरराजगदापाणिः कुबेरैव संयुगे ते प्रतस्तुः महात्मानः अमरावत्याः सुरा इव तान् गजैश्च तुरङ्गैश्च रथैश्च अम्बुदनिस्वनैः अनुत्पेतुः महात्मानः राक्षसाः प्रवर आयुधाः ते विरेजुः महात्मानः कुमाराः सूर्यवर्चसः किरीटिनः श्रियाजुष्टागृहाः दीप्तैव अम्बरे
प्रगृहीता बभौ तेषां शस्त्राणाम् आवलिः सिता शरदभ्रप्रतीकाशाः हंसावलिरिव अम्बरे मरणं वापि निश्चित्य शत्रूणां वा पराजयम् इति कृत्वा मतिं वीराः सञ्जग्मुः संयुगार्तिनः जगर्जुः च प्रणेदुश्च चिक्षिपुश्चापि सायकान् जगृहुश्च महात्मानः निर्यान्तः युद्धदुर्मदाः स्वेडित आस्फोटितानां वै सञ्चचाल इव मेदिनी रक्षसां सिंहनादैश्च संस्फोटितम् इव अम्बरं ते अभिनिष्क्रम्य मुदिताः राक्षसेन्द्राः महाबलाः ददर्शुः वानर अनीकं समुद्यत शिलानगं हरयः अपि महात्मानः ददृशु राक्षसं बलम् हस्ति अश्वरथसंवादं किङ्किणीशतनादितं नीलजीमूतसङ्काशं समुद्यत महायुधं दीप्त अनलरविप्रक्यैः नैऋतैः सर्वतोवृतं तद्दृष्ट्वा बलमायाथं लब्धलक्षाः प्लवङ्गमाः समुद्यत महाशैलाः प्रणेदुः मुहुर्मुहुः अमृष्यमाणा रक्षांसि प्रतिनर्दन्तवानराः ततः उत्कृष्टरवं निशम्य रक्षोगणाः वानरयूतपानाम् अमृष्यमाणाः परहर्षमुग्रं महाबलाः भीमतरं प्रणेदुः ते राक्षसबलं घोरं प्रविश्य हरियूतपाः विचेरुः उद्यतैः शैलैः नगाः शिखरिणः यथा केचिदाकाशमाविश्य केचिदूर्व्यां प्लवङ्गमाः रक्षसैन्येषु संक्रुद्धाः केचिद्रुमशिलायुधाः द्रुमांशविपुलस्कन्दान् गृह्य वानरपुङ्गवाः तद्युद्धम् अभवद्घोरं रक्षो वानरसङ्कुलं ते पादशिलाशैलैः चक्रुः वृष्टिम् अनूपमान् बाणोगैः वार्यमाणाश्च हरयः भीमविक्रमाः सिंहनादन् विनेदुश्च रणे राक्षसवानराः शिलाभिश्च चूर्णयामासुः यातुदानान् प्लवङ्गमाः निर्जग्नुः संयुगे क्रुद्धाः कवच आभरण आवृतान् केचित् रथगतान् वीरान् गजवाजिगतानपि निर्जग्नुः सहसा आप्लुत्य यातुदानान् प्लवङ्गमाः शैलशृङ्ग अन्वित अङ्गाः ते मुष्टिभिः वान्तलोचनाः चेलुः पेतुश्च नेदुश्च तत्र राक्षसपुङ्गवाः राक्षसाश्च शरैस्तीक्ष्णैः बिबिदुः कपिकुञ्जरान् शूलमुद्गरखड्गैश्च जग्नुः प्रासैश्च शक्तिभिः अन्योन्यं पातयामासुः परस्परजय ऐशिनः रिपुशोणितदिग्धाङ्गाः तत्र वानरराक्षसाः ततः शैलैश्च खड्गैश्च विसृष्टैः हरिराक्षसैः मुहूर्तेन आवृता भूमिः अभवत् शोणित उच्छिता विकीर्णैः पर्वत आकारैः रक्षोभिः अभिमर्दितैः आसीत् वसुमती पूर्णा तदा युद्धमद अन्वितैः आक्षिप्ताः क्षिप्यमाणाश्च भग्नशैलाश्च वानराः पुनरङ्गैः तदा चक्रुः आसन्नाः युद्धम् अद्भुतं वानरान् वानरैः एव जग्नुः ते नैऋतर्षभाः राक्षसान् राक्षसैरेव जग्नुः ते वानरा अपि आक्षिप्य च शिलाशैलान् जग्नुस्ते राक्षसास्तदा तेषां च आच्छिद्य शस्त्राणि जग्नु रक्षांसि वानराः निर्जग्नुः शैलशृङ्गैश्च बिबिदुश्च परस्परं सिंहनादान् विनेदुश्च रणे राक्षसवानराः छिन्नवर्मतनुत्राणाः राक्षसा वानरैर्हताः रुदिनं प्रसृताः तत्र रससारम् इव द्रुमाः रथेन च रथं चापि वारणेनापि वारणं हयेन च हयं केचित् निर्जग्नुः वानरारणे क्षुरप्रैः अर्धचन्द्रैश्च बल्लैश्च निशितैश्वरैः राक्षसा वानरेन्द्राणां बिबिदुः पादपांशिलाः विकीर्णाः पर्वतास्तैश्च द्रुमच्छिन्नैश्च संयुगे हतैश्च कपिरक्षोभिः दुर्गमा वसुधा अभवत् ते वानरा गर्वितहृष्टचेष्टाः सङ्ग्राममासाद्य भयं विमुच्य युद्धं स्म सर्वे सह राक्षसैस्ते नानायुधाः चक्रुः अधीनसत्त्वाः तस्मिन् प्रवृत्ते तुमुले विमर्दे प्रहृष्यमाणेषु वलीमुखेषु
निपात्यमानेषु च राक्षसेषु महर्षयः देवगणाश्च नेदुः ततो हयं मारुततुल्यवेगम् आरुह्य शक्तिं निशितां प्रगृह्य नरान्तकः वानरसैन्यमुग्रं महार्णवं मीन इव आविवेश स वानरान् 700 वीरः प्रासेन दीप्तेन विनिर्बिभेद एकक्षणेन इन्द्ररिपुः महात्मा जगान सैन्यं हरिपुङ्गवानां ददृश्च महात्मानं हयपृष्ठप्रतिष्ठितं चरन्तं हरिसैन्येषु विद्याधरमहर्षयः स तस्य ददृशे मार्गः मांसशोणितकर्दमः पतितैः पर्वताकारैः वानरैरभिसंवृतः यावद्विकम्पितुं बुद्धिं चक्रुः प्लवङ्गपुङ्गवाः तावद् एतान् अतिक्रम्य निर्बिभेद नरान्तकः ज्वलन्तं प्रासमुद्यम्य सङ्ग्राम अग्रे नरान्तकः ददाग हरिसैन्यानि वनानि इव विभावसुः यावदुत्पाटयामासुः वृक्षान् शैलान् मनोकसः तावत् प्रासगताः पेतुः वज्रकृता इव अचलाः दिक्षु सर्वासु बलवान् विचचार नरान्तकः प्रमृद्घन सर्वतः युद्धे प्रावृट्काले यदा अनिलः न शेकुः दावितुं वीराः न स्थातुं स्पन्दितुं भयात् उत्पतन्तं स्थितं यान्तं सर्वान् विव्याध वीर्यवान् एकेन अन्तककल्पेन प्रासेन आदित्यतेजसा भग्नानि हरिसैन्यानि निपेतुः धरणीतले वज्रनिष्पेषसदृशं प्रासस्य अभिनिपातनं न शेकुः वानराः सोढुं ते विनेदुः महास्वनं पततां हरिवीराणां रूपाणि प्रचकाशिरे वज्रभिन्न अग्रकूटानां शैलानां पततामिव ये तु पूर्वं महात्मानः कुम्भकर्णेन पातिताः ते स्वस्थाः वानरश्रेष्ठाः सुग्रीवम् उपतस्थिरे प्रेक्षमाणः स सुग्रीवः ददृशे हरिवाहिनी नरान्तकभयत्रस्तां विद्रावन्तीं यतस्ततः विद्रुतां वाहिनीं दृष्ट्वा स ददर्श नरान्तकं गृहीतप्रासम् आयान्तं हयपृष्ठप्रतिष्ठितं दृष्ट्वा उवाच महातेजाः सुग्रीवः वानराधिपः कुमारमङ्गदं वीरं शक्रतुल्यपराक्रमं गच्छयेनं राक्षसं वीरं यो असौ तुरगम् आस्थितः क्षोभयन्तं हरिबलं क्षिप्रं प्राणैः वियोजय स भर्तुवचनं श्रुत्वा निष्पपात अङ्गदः तदा अनीकान् मेघसङ्काशात् अंशुमानिव वीर्यवान् शैलसङ्घातसङ्काशः हरीणाम् उत्तमः अङ्गदः रराज अङ्गदनसन्नद्धः स धातुः इव पर्वतः निरायुधः महातेजाः केवलं नकदं श्रवान् नरान्तकम् अभिक्रम्य वालिपुत्रः अब्रवीद्वचः तिष्ठ किं प्राकृतैः येभिः हरिभिः त्वं करिष्यसि अस्मिन् वज्रसंस्पर्शं प्रासं क्षिप्रं मम उरसि अङ्गदस्य वचः श्रुत्वा प्रचुक्रोध नरान्तकः सन्दश्य दशनैः ओष्ठं निःश्वस्य च भुजङ्गवत् अभिगम्य अङ्गदं क्रुद्धः वालिपुत्रं नरान्तकः स प्रासमाविद्य तदा अङ्गदाय समुज्ज्वलन्तं सहसा उत्ससर्ज स वालिपुत्रः उरसि वज्रकल्पे बभूव भग्नः न्यपतच्च भूमौ तं प्रासमालोक्य तदा विभग्नं सुपूर्णकृत्त उरगभोगकल्पं तलं समुद्यम्य स वालिपुत्रः तुरङ्गमस्य अभिजगानमूर्ध्नि निमग्नपादः स्फुटित अक्षितारः निष्क्रान्तजिह्वः अचलसन्निकाशः स तस्य वाजी निपपात भूमौ तलप्रहारेण विकीर्णमूर्धा नरान्तकः क्रोधवशं जगाम हतं तुरगं पतितं समीक्ष्य स मुष्टिमुद्यम्य महाप्रभावः जगानशीर्षे युधिवालिपुत्रम् अङ्गदः मुष्टिविशीर्णमूर्धा शुश्राव तीव्रं रुधिरं वृष उष्णं मुहुः विजज्ज्वालमुमोह चापि संज्ञां समासाद्य विसिस्मये च अथ अङ्गदः मृत्युसमानवेगं संवर्त्य मुष्टिं गिरिशृङ्गकल्पं निपातयामास तदा महात्मा नरान्तकस्य उरसि वालिपुत्रः स मुष्टिनिर्भिन्ननिमग्नवक्षा ज्वालावमन् शोणितदिग्धगात्रः नरान्तकः भूमितले पपात यथाचलः वज्रनिपातभग्नः तदा अन्तरिक्षे 13 उत्तमानावनौकसां चैव महाप्रनादः बभूव तस्मिन् निगते अग्रयवीर्ये नरान्तके वालिसुतेन सङ्ख्ये अथ अङ्गदः रामं
ராம மனப்பிரகர்ஷனம் சுதுஷ்கரம் தம் கிருத்தவான் ஹி விக்ரமம் விசிஸ்மயே சோபி அத பீமகர்மா புனश्च யுத்தே ச பபூவ ஹர்ஷிதः. इतिहासे श्रीमद् रामायणे वाल्मीकिआदिकाव्ये युद्धकाण्डे 59तमः सर्गः. सीतारामाभ्यां नमः. 70तमः सर्गः. नरातकं हतं दृष्ट्वा चुक्रुषुः नैऋतर्षभागः देवान्तकः त्रिमूर्धा च पौलस्त्यश्च महोदरः आरूढः मेघसङ्काशं वारणेन्द्रं महोदरः वालिपुत्रं महावीर्यम् अभिदुद्राववेगवान् भ्रातृव्यसनसन्तप्तः तदा देवान्तकः बलि आदाय परिगं घोरम् अङ्गदं सम् अभिद्रवत् रथम् आदित्यसङ्काशं युक्तं परमवाजिभिः आस्ताय त्रिशिरावीरः वालिपुत्रमथ अभ्यगात्. स त्रिभिः देवदर्पघ्नैः राक्षसेन्द्रैः अभिद्रुतः वृक्षम् उत्पाटयामास महाविटपमङ्गदः. देवान्तकाय तं वीरः चिक्षेप सहसा अङ्गदः महावृक्षं महाशाकं शक्रः दीप्तम् इव अशनिम्. त्रिश्राः तं प्रचिच्छेद शरैः आशीविशोपमैः स वृक्षं कृत्तमालोक्य उत्पपात. तदा अङ्गदः स ववर्ष ततो वृक्षान् शिलाश्च कपिकुञ्जरः तान् प्राचिच्छेद संक्रुद्धः त्रिशिरा निशितैः शरैः परिग अग्रेण तान् वृक्षान् बभञ्ज. स महोदरः त्रिशिराश्च अङ्गदं वीरम् अभिदुद्राव सायकैः गजेन सम् अभिधृत्य वालिपुत्रं महोदरः जगान उरसि संक्रुद्धः तोमरैः वज्रसन्निभैः. देवान्तकश्च संक्रुद्धः परिगेण तदा अङ्गदम् उपगम्य अभिहत्य आशु व्यपचक्राम वेगवान्. स त्रिभिः नैऋतश्रेष्ठैः युगपत् सम् अभिद्रुतः. स न विव्यते महातेजा वालिपुत्रः प्रतापवान्. स वेगवान् महावेगं कृत्वा परमदुर्जयः तलेन सम् अभिधृत्य जगान अस्य महागजं. तस्य तेन प्रहारेण नागराजस्य संयुगे पेततुः नयने तस्य विननाश. स कुञ्जरः विषाणं च अस्य निष्कृत्य वालिपुत्रः महाबलः देवान्तकम् अभिधृत्य ताडयामास संयुगे. स विह्वलस्तु तेजस्वी वात उद्धूत इव द्रुमः लाक्षारस सवर्णं च शुश्राव रुधिरं महत्. अत आश्वास्य महातेजाः कृष्णा देवान्तकः बलि आविद्य परिगं वेगात् आजगान. तदा अङ्गदं परिग अभिहतश्चापि वानरेन्द्र आत्मजः. तदा जानुभ्यां पतितः भूमौ पुनरेव उत्पपातः. तम् उत्पतन्तं त्रिशिराः त्रिभिः बाणैः अजिग्मगैः घोरैः हरिपतेः पुत्रं ललाटे अभिजगानः. ततो अङ्गदं परिक्षिप्तं त्रिभिः नैऋतपुङ्गवैः हनुमानत विज्ञाय नीलश्चापि प्रतस्ततुः. ततश्चिक्षेप शैलाग्रं नीलः त्रिशिरसे. तदा तद्रावणसुतः धीमान् बिभेद निशितैः शरैः तद्बाणशतनिर्भिन्नं विदारित शिलातलं. स विस्फुलिङ्गं सज्ज्वालं निपपात गिरेः शिरः. स विजृम्भितम् आलोक्य हर्षा देवान्तकः बलि परिगेण अभिदुद्राव मारुत आत्मजम् आहवे. तम् आपतन्तम् उत्पत्य हनुमान् कपिकुञ्जरः आजगान. तदा मूर्ध्नि वज्रकल्पेन मुष्टिना शिरसि प्राहरद्वीरः. तदा वायुसुतो बली नादेन अकम्पयञ्चैव राक्षसान्. स महाकपिः स मुष्टिनिष्पिष्टविभिन्नमूर्धा निर्वान्तदन्त अक्षिविलम्बि जिह्वः. देवान्तकः राक्षसराजसूनुः गत असुः उर्व्यां सहसा पपात. तस्मिन् हते राक्षसयोधमुख्ये महाबले संयति देवशत्रौ. क्रुद्धः त्रिशीर्षः निशित अस्त्रमुग्रं स्ववर्षनील उरसि बाणवर्षं. महोदरस्तु संक्रुद्धः कुञ्जरं पर्वतोपमं भूयः सम् अधिरुह्य आशु मन्दरं रश्मिवान् इव. ततो बाणमयं वर्षं नीलस्य उपरि अपातयत्. गिरौ वर्षं तडिच्चक्रचापवान् इव तोयदः. ततः शरवोगैः अभिवृश्यमाणः विभिन्नगात्रः कपिसैन्यपालः नीलः बभूव. अथ विसृष्टगात्रः विष्टम्बितः तेन महाबलेन. ततस्तु नीलः प्रतिलब्धसंज्ञः शैलं समुत्पाट्य स वृक्षखण्डं. ततः समुत्पत्य महा उग्रवेगः महोदरं तेन जगान मूर्ध्नि. ततः स शैल अभिपन्न अपातभग्नः
भग्नः महोदरः तेन महाद्वीपेन व्यामोहितः भूमितले गत असुः पपात वज्र अभिगतः यथा अद्रिः पितृव्यं निहतं दृष्ट्वा त्रिशिराः चापमाददे हनुमन्तं च संक्रुद्धः विव्याध निशितैशरैः स वायुसूनुः कुपितश्चिक्षेप शिखरं गिरेः त्रिशिरः तच्छरैः तीक्ष्णैः बिभेद बहुधा बलि तद्व्यर्थं शिखरं दृष्ट्वा द्रुमवर्षं तदा कपिः विससर्जरणे तस्मिन् रावणस्य सुतं प्रति तम् आपतन्तम् आकाशे द्रुमवर्षं प्रतापवान् त्रिशिरा निशितैर्बाणैश्चिच्छेद स ननाद च हनुमान्स्तु समुत्पत्य हयं त्रिशिरसः तदा विदधार नखैः क्रुद्धः नागेन्द्रं मृगराडिव अथ शक्तिं समासाद्य कालरात्रिम् इव अन्तकः चिक्षेप अनिलपुत्राय त्रिशिरा रावण आत्मजः दिवक्षिप्ताम् इव उल्कां तां शक्तिं क्षिप्ताम् असङ्गतां गृहीत्वा हर्षार्दोलः भवञ्ज च ननाद च तां दृष्ट्वा घोरसङ्काशां शक्तिं भग्नां हनुमता प्रहृष्टा वानरगणाः विनेदुः जलदा यथा ततः खड्गं समुद्यम्य त्रिशिरा राक्षसोत्तमः निचखान तदा खड्गं वानरेन्द्रस्य वक्षसि खड्गप्रहार अभिगतः हनुमान् मारुतात्मजः आजगान त्रिमूर्धानं तलेन उरसि वीर्यवान् स तल अभिगतः तेन स्रस्तहस्त आयुधः भुवि निपपात महातेजाः त्रिशिराः त्यक्तचेतनः स तस्य पततः खड्गं तम् आच्छिद्य महाकपिः ननादगिरिशङ्काशः त्रासयन् सर्वराक्षसान् अमृष्यमाणः तं घोषम् उत्पपात निशाचरः उत्पत्य च हनुमन्तं ताडयामास मुष्टिना तेन मुष्टिप्रहारेण सञ्चुकोप महाकपिः कुपितश्च निजग्राह किरीटे राक्षसर्षभं स तस्य शीर्षाणि असिनाशितेन किरीटजुष्टानि सकुण्डलानि क्रुद्धः प्रचिच्छेद सुतो अनिलस्य त्वष्टुः सुतस्य इव शिरांसि शक्रः तानि आयत अक्षाणि अगसन्निभानि प्रदीप्तवैश्वानरलोचनानि पेतुः शिरांसि इन्द्ररिपोः पृथिव्यां ज्योतिंषि मुक्तानि यथा अर्कमार्गात् तस्मिन् हते देवरिपौ त्रिशीर्षे हनुमता शक्रपराक्रमेण नेदुः प्लवङ्गाः प्रचचाल भूमि रक्षांसि अथ दुद्रुविरे समन्तात् हतं त्रिशिरं दृष्ट्वा तथैव च महोदरं हतौ प्रेक्ष्य दुरादर्शौ देवान्तकनरान्तकौ चुकोप परम अमर्षि मत्तः राक्षसपुङ्गवः जग्राह अश्चिष्मतीं चापि गदां सर्व आयसीं तदा विराजमा हेमपट्टपरिक्षिप्तां मांसशोणितपेनिलां विराजमानां विपुलां शत्रुशोणिततर्पितां तेजसा सम्प्रतीप्त अग्रां रक्तमाल्यविभूषिताम् ऐरावत महापद्म सार्वभौम भयावहां गदाम् आदाय संक्रुद्धः मत्तः राक्षसपुङ्गवः हरीन् सम अभिदुद्राव युगान्त अग्निरिव ज्वलन् अथ ऋषभः समुत्पत्य वानरः रावण अनुजं मत्त अनीकम् उपागम्य तस्थौ तस्य अग्रतः बलि तं पुरस्तात् स्थितं दृष्ट्वा वानरं पर्वतोपमम् आजगान उरसि क्रुद्धः गदया वज्रकल्पया स तया अभिहतः तेन गदया वानरर्षभः भिन्नवक्षाः समादूतः शुस्राव रुधिरं बहु स सम्प्राप्य चिरात् संज्ञां ऋषभः वानरेश्वरः क्रुद्धः विस्फुरमाण ओष्ठः महापार्श्वम् उदैक्षत स वेगवान् वेगवत् अभ्युपेत्य तं राक्षसं वानरवीरमुख्यः संवर्त्य मुष्टिं सहसा जगान बाह्वान्तरे शैलनिकाशरूपः सकृत्तमूलः सहसैव वृक्षः क्षित उपपात क्षतज उक्षित अङ्गः तां च अस्य घोरां यमदण्डकल्पां गदां प्रगृह्य आशु तदा ननाद मुहूर्तमासीत् स गदा गत असुकल्पः प्रत्यागतात्मा सहसासुरारिः उत्पत्य सन्ध्या अभिसमानवर्णः
तं वारिराज आत्मजम् अजगान स मूर्छितः भूमितले पपात मुहूर्तमुत्पत्य पुनः ससंज्ञः तामेव तस्य वराद्रिकल्पां गदां समाविद्य जगानसङ्ख्ये सा तस्य रौद्रा उपेत्य देहं रौद्रस्य देव अध्वर विप्रशत्रोः बिभेद वक्षः शतजं च भूरि शुस्राव धातु अम्ब इव अद्रिराजः अभिदुद्राव वेगेन गदां तस्य महात्मनः तां गृहीत्वा गदां भीमाम् आविद्य च पुनः पुनः मत्त अनेकं महात्मा स जगान रणमूर्धनि स स्वया गदया भग्नः विशीर्ण दशन इक्षणः निपपात तदा मत्तः वज्राहतैव अचलः विशीर्णनयने भूमौ गतसत्त्वे गत आयुषी पतिते राक्षसे तस्मिन् विद्रुतं राक्षसं बलं तस्मिन् हते भ्रातरि रावणस्य तन्नैऋतानां बलम् अर्णवाभं त्यक्त आयुधं केवल जीवितार्थं दुद्राव भिन्न अर्णव सन्निकाशम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 70तमः सर्गः। सीतारामाभ्यां नमः।